राम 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 ராம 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 ராம் ஸ்ரீ ராமநாம சங்கீதம்க்கு ஜெய். ஸ்ரீ ஹரே நம. இப்போ ஸ்ரீமத் பாகவதத்தில் 11வது ஸ்கந்தம் பாராயணம் பண்ணலாம். 10வது ஸ்கந்தத்தோடு பூர்த்தி பண்ணியிருக்கோம். 11வது ஸ்கந்தம் பாராயணம் பண்ணலாம். ஓம் நமோ பகவதே வாசுதேவாய. ஸ்ரீமத் பாகவதம் 11வது ஸ்கந்தத்தில் முதல் அத்தியாயம் பாராயணம் பண்ணலாம். ஓம் நமோ பகவதே வாசுதேவாய. ஸ்ரீமத் பாகவத மகாபுராணம் ஏகாதச ஸ்கந்தः அத பிரதமோऽध्यायः. श्री भ्रातरायनिरुवाच कृत्वा दैत्यवधं कृष्णः सरामो यदिविव्रतः भुव अवतारयद्भारं जविष्टं जनयन् कलिं योगोपितः सुबह पाण्डुसुधा सपत्नैस्तुत्यूत हेरणख चग्रहणादिविस्तान् कृत्वा निमित्तमितरे दरद समेदन हत्वान् हरत् शिदिभारमेशः भूभारराजं प्रतनां यदिभिर्निरस्य गुप्तैः स्वबाहुभिरचिन्तयत् अप्रमेयः मन्ये अवनेर्ननु मधो अप्यगतं हि भारं यत्यादवं कुलमहो अभिषह्यामास्ते नैवान्यद परिभव अस्य भवेत् कथञ्चित् मत्संशयस्य विभुवन् अहनस्य नित्यम् अन्धकलिं यदकुलस्य विधायवेन स्तम्भस्य वक्ष्णिमिव शान्तिमुपैमिदाम एवं व्यवसितो राजन् सत्यसङ्कल्पेश्वरः साभव्याजनव प्राणं सञ्जह्रे स्वकुलं विभुः स्वमूर्त्या लोहलावण्य निर्मुक्त्यां लोचनं द्रुमं गिर्विस्तः स्मरतां चित्तं पतिस्थानि क्षतां क्रियाः आचित्य कीर्तिं सश्लोकमविदत्य ह्यञ्जसानुगौ तम अनया परिष्यन्तीत्याघात् स्वं पदमेश्वरः राजोवाच ब्रह्मण्याणां पदन्याणां नित्यं वृत्तोपसेविनां विप्रशापः कथमभूत् वृष्टेन कृष्णचेतसां यन्निमित्त सवैसाभो यातृशोत्विरसत्तम कथमेहात्मनां वेद एतत् सर्वं वदस्व मे. श्रीशुगवाच बिभ्रत्वभू सकलसुन्दर सन्निवेशं कर्माचरन् भविसमङ्गलम् आप्तकामः आस्ताय धाम रममाण उदारकीर्तिः संहर्तमैच्छत कुलं स्थितकृत्यशेषः कर्माणि निपुण्य निबहानि सुमङ्गलानि गाय जगत् कलिमलाभहराणि कृत्वा कालात्मना निवसतः यद्देवगेः पिण्डारकं समगमन् मणयो निसृष्टः विश्वामित्रासितकन्भो दुर्वास भृगुरङ्गिराः काश्यपो वामदेव अत्र वसिष्ठनारदातज्ञः क्रीडन्तस्तान् उपव्रज्य कुमारयुधनन्तनः अपसङ्गृह्य पपृच्छुर् अभिनीतवत् देवेशयित्वा स्त्रीवेषः साम्बं जाम्बवती सुदम् एषा पृच्छति वो विप्र अन्तर्वत्या आसीदेक्षणा प्रष्टुं विलज्जति साक्षात् प्रबुद्धामोघ दर्शनः प्रशोष्यन्ति बुधकामां किं स्वित् सञ्जनयिष्यति एवं प्रदत्तमुनयस्तानूचुः कुपिता जनयिष्यति ओमन्ता मुसलं कुलनाशनं तच्छुत्वादे अधिसन्तस्ता यमुच्च सहसोदरं साम्बस्य ततृषस्तस्मिन् मुसलं कल्वयस्मयं किं कृतमन्तवाक्येन किं वदिष्यन्ति नो जनाः इति विक्वलिता गेहान्नादाय मुसलं ययुः तच्चोबनीय सदसि परिम्लानमुहर्षयः रक्तः अवेदयाञ्चक्रुः सर्वयादवसन्निधव स्वत्पामोघं विप्रसावं दृष्ट्वा च मुसलं नृप विस्मिता भयसन्त्रस्तः बभूवद्वारघोगसः तच्चोर्नयत्वा मुसलं यद्राजत्स आहुकः समुद्रसरणं प्रास्किल्लोहं चास्त्यावशेषितं कश्चिन्मत्स्यो अकसिल्लोहं चूर्णानि तरलिस्ततः मुख्यमानने वैलायां लक्नान्यासन् किलैरहाः मत्स्यगृहीतो मत्स्यक्नेः जालेनान्यैः सहार्णवये तस्योदरगतं लोहं शल्ये लुप्तको अकुरुत् भवन्याद् सर्वात् ईश्वराभि तदन्यत कर्तुं नैच्छत् प्रसापं कालरूपी अन्वमोदत. इति श्रीमद्भागवते महापुराणे परमहंसमिदं
एकादशस्कन्धे प्रथमोऽध्यायः श्री नमः शर्मश्री नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द जय जानिकान्तस्मरणं जय जय राम राम आञ्जनेय स्वामी की जय। अथ तृतीयोऽध्यायः श्रीशुकोवाच गोविन्दभुजगुप्तायां द्वारवत्यां गुरुत्वः अवासीन्नारदो अवीक्ष्णं कृष्णोपासनलालसः को नु राजनिन्द्रियवान् मुहन्तचरणाम्बुजं न भजेत् सर्वतो मृत्युर् अमरोत्तमैः तमेकदा तु ते वर्षे वसुदेवगृहागतम् अच्युतं सुखमासीनम् अभिवाद्येदमब्रवीत्। वसुदेव उवाच भगवन् भवतो यात्रा स्वस्तिके सर्वदेहिनां कृपणानां यत्र यदा पितृरुत्तमश्लोकवत्मनां बोधानं देवचरितं दुःखाय च सुखाय च सुखायैव हि साधनां त्वादृशाम् अच्युतात्मनां भजन्ति ये यदा देवान् देवा अपि तदैव तान् चायैव कर्म सचिवः साधवो दीनवत्सलः ब्रह्मस्तदापि पृच्छामो धर्मान् बाहवतांस्तव यात् श्रुत्वा श्रद्धया मत्यमुच्यते सर्वतोपयात् अहं किल पुराणन्तं प्रजातो अभिमुक्तिदम् अपूजयं न मोक्षाय मोहितो देवमायया यदा विचित्रव्यसनात् भवद्भिर्विश्वतोपयात् मुच्येम ह्यञ्जसैः वार्ता तदा न शादि सुव्रत। श्रीशुकोवाच राजन्नेवं कृतप्रश्नो वसुदेवेन धीमता वेदस्तमाह देवर्षेर्हरेः संस्वारितो गुणैः नारदोवाच सम्यक् एतत् व्यवसितं भवतः सात्वतश्रव यत्पृच्छसे बाहवदान् धर्मस्त्वं विश्वपावनान् शुद्धो अनुपठितो ध्यात आतुतो वा अनुमोदितः सत्यपुणति सद्धर्मो देवविश्वत्रुहो अभिः त्वया परमकल्याणः पुण्यश्रवणकीर्तनः स्मारितो भगवानत्य देवनारायणो मम अत्र उदाहरन्ति इमम् इतिहासं पुरातनम् आश्रवाणं च संवादं विदेहस्य महात्मनः प्रियव्रतो नाम सुधो मनो स्वायम्भुवस्यः दस्याग्नित्रस्ततो नाविर्वृषभस्त्वत्सुतः स्मृतः तमाहुर्वासुदेवांसं मोक्षधर्मविवक्षया अवतीर्णं सुतसदं तस्यासीत् ब्रह्मपारकं देशं वै भारतो ज्येष्ठः नारायणपरायणः विख्यातं वर्षमेतत् यन्नाम्ना भारतमद्भुतं स भुक्तवहं त्यक्तेमां निर्गतस्तपसा हरिम् उपासीनस्तत्पदवीं लेभे वै जन्मभिस्त्रिभिः देशं नवनवत्वेव पदयो अस्य समन्ततः कर्मतन्त्रप्रणेतार एकाशीतित्वजातीयः नवाबपन्न महाबाह मुनयो शर्तशंसिनः श्रमणवादरशन आत्मविद्या विशारदाः। कबीर्हरिरन्तरिक्ष प्रबुद्धः पिप्पलायनः आविर्हतत्रमिडश्चमसः करभाजनः दयेदे बहुद्रवं विश्वं सततात्मकम् आत्मना व्यतिरेकेन पश्यन्तो व्यचरन् महिम् अव्यहदेष्टकतयः सुरसिद्धसात्य गन्धर्वयक्षनरकिन्नर नागलोकान् मुक्ताचरन्ति मुनिचारणं बोधनाथ विद्याधरत्वजगवां भवनानि कामं दये गता निमे सत्रम् उपजग्मुर् यदृच्छया विदायमानं ऋषिभिर् अजनाभि महात्मनः तान् दृष्ट्वा सूर्यसङ्कासान् महाबाहवदान् नृपः यजमानः अग्नयो विप्राः सर्व एव उपदस्तिरे विदेहस्तान् अभिप्रत्य नारायणपरायणान् प्रीतः सम्भोजयन् चक्रे आसनस्तान् यथार्हतः तान् रोचमाणान् स्वरुचः ब्रह्मपुत्रोपमान् नव पप्रच्छ परमप्रीतः प्रश्रया प्रणतो नृपः। विदेह उवाच मन्ये भगवतः साक्षात् पार्षदान् वो मधुत्विषः विष्णुबोधानि लोकानां पावनाय चरन्ति दुर्लभो मानुषो देहो देहिनां क्षणपङ्कुरः तत्रापि दुर्लभं मन्ये वैकुण्ठप्रियदर्शनम् अदा आत्यन्तिकं क्षेमं पृच्छामः भवतो अनघाः संसारेऽस्मिन् क्षणत्व अभि सत्सङ्गस्येऽपि नृणां धर्मान् बाहवदान् ब्रुद यदि न श्रूयते श्रुतये क्षमं ये प्रसन्न प्रपन्नाय दास्यत्यात्मानमभ्यजः। श्रीनाथोवाच ये वन्दे निमिना पृष्ठावस्ते महत्तमाः परिपूज्य अपूर्वन् प्रीत्या सतस्त्यत्विजं नृपम्। कविरुवाच मन्याहुतश्चिद्भयम् अच्युतस्य पादभुजोपसनमत्र नित्यम् उद्विग्नबुद्धिरसदात्मभावात् विश्वात्मना यत्र निवर्तते भूयः ये वै भगवता प्रोक्ता उपाया ह्यात्मलप्तये अंजपुंसामविदुषां वित्ति बाहवदान् हितान्
यानास्ताय नरो राजन् न प्रमत्येत कथिचित् दावनिमील्य वा नेत्रेण स्खलेन्न पदेदिह कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा अनुसृतस्वभावात् करोति यत् सकलं परस्मै नारायण येदि समर्पयेत्तत् वयं तृतीया अभिनिवेशद स्यात् ईशादभेदम् अभेदस्य विभज्यो स्मृतिः तन्मययादो बुधः आपचित्तं भक्त्यैखेयेषं गुरुदेवतात्मा अविद्यमानाप्यपवादि हि त्वयोर्त्यादधिया स्वप्नमनोरथौ यथा तत् कर्मसङ्कल्पविकल्पकं मनो बुधो निरुन्त्यादभयं ततः स्यात् शृण्वन् सुभद्राणि रथाङ्कपाणि जन्मानि कर्माणि च यानि लोके गीतानि नामानि तदर्थकानि गायन् विलज्जो विचरेत् असङ्गः एवं व्रत स्वप्रियनामकीर्त्या जातानुरागो एवं व्रत स्वप्रियनामकीर्त्या जातानुरागो तदचित्त उच्चैः हसत्यतो रोदिति दौदिका यदि उन्मादवन् नृत्यति लोकबाह्यः कम्बायमग्निं शरणमहिं च ज्योतिंषे सत्पाणि दिशो द्रुमादीन् सरित्समुद्रांश्च हरे शरीरं यत्किञ्च बोधं प्रणमेत् अनन्यः भक्तिं फलेशानुभवो विरक्तिरन्यत्र चैष त्रिकैककालः प्रपद्यमानस्य यदा स्नतस्योः दृष्टिपुष्टिः श्रुतवायु अनुकासम् इत्याच्युताङ्घ्रिं वजतो अनुवृत्त्या भक्तिर्विरक्तिर्भगवत् प्रबोधः भवन्ति वै बाहवदस्य राजमस्ततः परामशान्तिमुपैति साक्षात् राजवाच अदबाहुदं ब्रूद यद्धर्मो यादृशो नृणाम यदाचरति यद्ब्रूदं ब्रूदे ये लिङ्गे भगवत्प्रियः हरिर्वाच सर्वभूतेषु यः पश्यत् भगवद्भावम् आत्मनः बोधानि भगवत्यात्मन्येष बाहुतोत्तमः ईश्वरे तदादीनेषु पारिषु तृषसु च प्रेम मैत्री कृपोपेक्षा य करोति स मध्यमः अर्चयां येव हरये पूजं यः सत्तये हते न तद्भक्तेषु चान्येषु स भक्तः प्राकृतस्पृतः गृहीत्वा अभीन्द्रियैरर्थान् यो न द्वेष्टिन्न हृष्यति विष्णुर्मायामिदं पश्यन् स वै बाहुतोत्तमः देहेन्द्रियप्राणमनोधियां यो जन्मप्ययक्षुद्वय दर्शकृच्छैः संसारधर्मे अभिमुख्यमानः स्मृत्यां हरिर्भागवतप्रधानः न कामकर्मपि जनम यस्य चेतसि सम्भवः वासुदेवैकनिलयः स वै बाहुतोत्तमः न यस्य जन्मकर्मप्यां न वर्णाश्रमजातिभिः सद्यते अस्मिन् अहं भावो देहे वै स हरिप्रियः न यस्य स्वपरयदि वित्तेष्वात्मनि वापिता सर्वभूत समशान्त स वै बाहुतोत्तमः त्रिभुवन विभवहेतवे अप्यखुण्ड स्मृतिर् अजितात्मसुरादिभिर्विमृक्यात् चलति भगवत्य पदारविन्दलवनिमिषार्थमपि य स वैष्णवाक्रियः भगवतवरुविक्रमाङ्घ्रिशाखा नगमणिचन्द्रिकया निरस्ततावे यदि कथमुपसीदतां पुनः स प्रभवति चन्द्र इवोदिते अर्कतापः विसृजति हृदयमन्न यस्य साक्षात् हरिरवसा अभिहितो अभ्यघोगनाशः प्रणयरशनया त्रिदाङ्घ्रिपद्मः स भवति भागवतप्रधानमुक्तः इति श्रीमद्भागवते महापुराणे पारमहंस्यसंहितायाम् एकादशस्कन्धे तृतीयोऽध्यायः शरणमः गोपिकाजीवनस्मरणं गोविन्द गोविन्द। अथ तृतीयोऽध्यायः राजोवाच परस्य विष्णुर्यस्य मायिनामपि मोहिनीं मायां वेदुमिच्छामः भगवन्तो ब्रुवन्तनः नानतृप्ये दुषन् युष्मत्वचो हरिकथामृतं संसारतापनिस्तापो निस्तप्तो मत्यस्तत्तापं वेषजम्। अन्तरिक्षोवाच एभिर्भूतानि भूतात्मः महाभूतिर्महाभुजः ससर्जोच्चावचान्यात्य स्वमात्रात्मप्रसिद्धये एवं सृष्टानि भूतानि प्रविष्टः पञ्चधातुभिः एकदा दशदा आत्मानं विभज्यजुषते गुणान् गुणैर्गुणान् स भुञ्जानः आत्मप्रत्योदितः प्रभुः मन्यमाण इदं सृष्टम् आत्मानं इह सज्जते कर्माणि कर्मभिः कुर्वन्
सन्निमित्तानि देहभृत्ते तत्तत् कर्मफलं कृष्णनं प्रमदाहि प्रमदीह सुगेधरं यत्तं कर्म कदुर्गच्छन् बह्वपत्रपः पुमान् आबोधसम्प्लवात् सर्ग प्रलयावस्नुते अवशः तादुपप्लव आसन्ने व्यक्तं द्रव्य गुणात्मकम् अनधिनिधनः कालो ह्यव्यक्ताय आवगच्छति सदवर्षो क्षणावृष्टिर् भविष्यत्तोल्पना भवे तत्कालोपचितो उष्णार्को लोकांस्तेन प्रदिविष्यति पातालतलम् आरभ्य सङ्कर्षणमुखानलः दहन् उत्शिको विश्वक् वर्तते वायुनेरितः सांवर्तको मेघगणो वर्षति स्म सदं समाः हस्ताभिर्लीयते सरले विराट् पदो विराजमुत्सृज्य वैरजः पुरुषो नृपः अव्यक्तिदं दृश्यते सूक्ष्मं निरन्तन इवाणलः राम राम चिंतन इवाणलः वायुना यदगन्ताभूः सरलत्वाय कल्पते सरलं तत्रसम ज्योतिष्वायोपकल्पते हृदरूपं तु तमसा वायुज्योतिः प्रलीयते यदा स्पर्श अवकाशेन वायुर्नभसि लीयते कालात्मनः हृदगुणं नभः आत्मनि लीयते इन्द्रियाणि मनोबुद्धिः सगवैकारिके नृपः प्रविशन्ति ह्यहङ्कारं स्वगुणैरहमात्मनि येषा माया भगवतः सर्गस्थित्यान्धकारिणी वर्णितास्माभिः किं भूयः शोधमिच्छसि राजवाच यदि ताम् ऐश्वर्यं मायां दुस्तराम् अकृतात्मभिः करन्त्यञ्च स्थूलदियो महर्ष इदमुच्यतां प्रवृत्त उवाच कर्मान् आरभमाणानां दुःखहत्यै सुखाय च पश्यत् पाह विपर्यासं वेदनिचारिणां दृढां नित्यार्तिदेन नित्येन दुर्लभेन आत्ममृत्युना प्रभावत्याप्तपशुभिः का प्रीति साधितैश्चलैः एवं लोकं परं विद्यान् अस्परं कर्मनिर्मितं सदुल्यातिशयत्वंसं यदा मण्डलवर्तिनां तस्मात् गुरु प्रपद्येत जिज्ञासुः श्रेय उत्तमं शाब्दे परेच्छ निष्णादं ब्रह्मण्य उपसमाश्रयम् तत्र बाहवदान्तर्मान् शिक्षेत् गुरुवात्मदैवतः अमायया अनुवृत्त्या यस् दुष्येत आत्मना आत्मदो हरिः सर्वदो मनस असङ्गमादो सङ्गं च साधुषु दयामैत्रीं प्रशयं च बोधेष्वत्त यथोचितं शौचं तपस्य दीक्षां च मौनं स्वाध्यायमार्जवं ब्रह्मचर्यमहिंसं च समत्वं त्वन्तु संज्ञयोः सर्वत्र आत्मेश्वरान्वीक्षां कैवल्यमनिकेतदां विवेक्तचेरवसनं सन्तोषं येन केनचित् श्रद्धां बाहुवदे शास्त्रे आनीन्तमन्यत्र चाभिः मनोवाक्कर्मदण्डं च सत्यं समतमावपि श्रवणं कीर्तनं ध्यानं हरिरद्भुतकर्मणः जन्मकर्मगुणानां च तत्तः अखिलचेष्टितं यष्टं दत्तं तपो जप्तं वृत्तं यच्चात्मनप्रियं दारान् सुधां गृहान् प्राणान् वयत् परस्मै निवेदनम् एवं कृष्ण आत्मनादेशो मनुष्यश्च सौहृदं परिचर्यां च उभयत्र महोत्सवसन्दृश साधुषो परस्परानुगतनं भावनं भगवत्यशः मिदो रतिर्मिदस्तुष्टिर्निवृत्तिर्मिद आत्मनः स्मरन्तस्मारयन्तश्च मिदो अमोघहरं हरिं भक्त्या सञ्जात्या भक्तिः विप्रत्युत्पलकां धनुं क्वचित् रुदन्त्यच्युतं
चिन्तया क्वचित् असन्ति तन्तन्ति वदन्त्यलौकिकाः नृत्यन्ति गायन्ति अनुशीलयन्त्यजं भवन्ति तुष्टिं परमेत्य निर्वृतः इति बाहवदानं धर्मान् शिक्षन् भक्त्या तदुत्तया नारायणपर्व मायाम् अंजस्तरति दुस्तरम् राजवाच नारायण अभिधानस्य ब्रह्मणः परमात्मनः दिष्टमर्हते न वक्तव्यं हि ब्रह्मवित्तमः पिप्पलायन उवाच स्थित्युत्पत्तिप्रलयहेतु अहेतुरस्य यत्स्वप्नजागरसुषुप्तिषु सत्त्वबहिश्च देहेन्द्रियासु हृदयानि चरन्ति येन सञ्जीवितानि तद्वेहि परं नरेन्द्र नैदन्मनो विशति बाहुत चक्षुरात्मा प्राणेन्द्रियाणि च यदा अनलमर्चषः स्वाहा शब्दविबोधकनिषेधतया आत्ममूलम् अर्थोक्तमाह यतृतेन निषेधसिद्धिः सत्त्वं रजस्तमेति त्रिवृत्ति एकमादौ सूत्रं महान् अहमिति प्रवदन्ति जीवं ज्ञानक्रियात् बलरूपदयोरुशक्ति ब्रह्मैव बाधि सदसश्च दयोः परं यत् आत्मातिचारण मरिष्यति नैदते हे असौ न क्षीयते सपणवित् व्यभिचारिणां हि सर्वत्र सस्वद् अणवाय उपलप्तिमात्रं प्राणो यतेन्द्रियबलेन विकल्पितं सत् अन्येषु पेषु दरुषु विनिश्चितेषु प्राणैः जीवम् उपधावति तत्र सन्ने यदिन्द्रियगणे अहमी च प्रसुप्तेः कूढस्थ आशयं वदते तत्र स्मृतिर्नः यर्ह्यब्जनाभ चरणैषणयोर्भक्त्या चेदो मलानि वेदमेत् गुणकर्मजानि अस्मिन् विशुद्ध उपलभ्यत आत्मतत्त्वं साक्षात् यदा अमलतृषो सवितृप्रकाशः राजवाच कर्मयोगं वदतः न पुरुषः येन संस्कृतः विधूयेहासु कर्माणि नैष्कर्म्यं विन्दते परम् एवं प्रश्नं ऋषिणः पूर्वम् अपृच्छं विदुरन्तिके न अब्रुवन् ब्रह्मणः पुत्रस्तत्र कारणमुच्यताम् आविर्होत्र उवाच कर्म अकर्म विकर्म इति वेदवादो न लौकिकः वेदस्य चैश्वरात्मत्वात् तत्र मुह्यन्ति सूरयः परोक्षवादो वेदो अयं बालानाम् अनुशासनं कर्ममोक्षाय कर्माणि हि विदत्ते शकतं यदा नाचरेत् तदस्तु वेदोक्तं स्वयमज्ञः अजितेन्द्रियः विकर्मणा ह्यधर्मेण नित्यमृत्युम् उपैति सः वेदोक्तमेव कुर्वाणः नित्सङ्ग अर्पितम् ईश्वरे नैष्कर्म्यं लभते सिद्धिं रोचनात्ता फलश्रुतिः या आशु हृदयक्रन्दिं निर्जिहिषु परात्मनः यदनोपचरेत् देवं तन्द्रोक्तेन च केशवं लब्धानुग्रह आचार्यात् देन सन्दर्शितागमः महापुरुषम् अप्यच्छन् मूर्त्याभिमतया आत्मनः शुचिः सम्मुखमासीन् प्राणसंयमनादिभिः पिण्डं विशोध्य संन्यास कृतरक्षो अर्चयत् हरिम् आचाद हृदये वाचापि यदा लब्धोपचारकैः प्रवेशित्य आत्मलिङ्गानि निष्पाद्य प्रोक्ष्य चासनम् पाद्यादीन् उपकल्प्यात् सन्निधाप्य समाहितः हृदादिभिः कृतन्यासो मूलमन्त्रेण चार्चयेत् साङ्गोपाङ्गं सभाषदां तं मूर्तिं स्वमन्त्रतः पाद्य अर्घ्य आचमनीयात्यैः स्नानवासो विभूषणैः कन्दमाल्याक्षतशक्भिर्धूपदीपोपहारकैः साङ्गं सम्भोज्य विधिवत् स्वस्तवैः स्तुत्वा नमेत् हरिम् आत्मानं तन्मयं चायन मूर्तिं सम्भोजयत् हरेः शेषमादाय शिरसि स्वदाम्नि उत्पास्य सत्कृतम् एवम् अर्कतो यादौ अदितौ हृदये चयः यजिश्चरम् आत्मानम् अचिरान्
ಮುಚ್ಯತೆ ಹಿ ಸಹ. இது ஸ்ரீமத் பாகவதே மகாபுராண பரமஹம்ச சமிதம் ஏகாதச ஸ்கந்தே ததியாத்தியாய. ரொம்ப கஷ்டமாக இதெல்லாம் படிக்கிறது, ஹிம்சை. நம்ம அழகாக ராமநாமம் சொல்லிட்டு போயிடலாம். ராம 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 ஸ்ரீ ராமநாம சங்கத்துக்கு ஜெய். ராம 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 ஸ்ரீ ஹரே நம ஸ்ரீ ஹரே நம. கோபிகா ஜீவனஸ்மரணம் கோவிந்தா கோவிந்தா. அத சதுர்த்தாத்தியாய. ஸ்ரீமத் பாகவதம் ஏகாதச ஸ்கந்தே अथ चतुर्थोऽध्यायः. राजोवाच यानि यानि हि कर्माणि यैः स्वच्छन्दजन्मभिः चक्रे करोति कर्ता वा हरिस्तानि ब्रुवन्तु नः. दुर्मिळवाच यो वा अनन्तस्य गुणान् अनन्तान् अनुक्रमिष्यन् सदु बालबुद्धिः रजांसि भूमिर्गणयेत् कथञ्चित् कालेन नैव अखिलशक्तिधाम्नः. बोधैर्यदा पञ्चभिर आत्मसृष्टैः पुरं विराजं विरचय्य तस्मिन् स्वांसेन विष्टः पुरुषाभिधानम् अवाप नारायणम् आदिदेवः. यत्काय एष भुवनत्रय सन्निवेशो यस्येन्द्रियस्तनुप्रधाम् ओवियेन्द्रियाणि ज्ञानं स्वतः स्वसनतो बलमोज इह सत्पादिभिः स्थितिलयोद्भव आदिकर्ता. आदौ अपृच्छद हृदे रजसास्य सर्गे विष्णुसुतो कृतपतिर्भुज धर्मसेतुः. पुत्रो अप्ययाय तमसा पुरुषस्य अद्य युद्युद्भवस्थितिलयाः सततं प्रजासु. धर्मस्य दुहितर्यजनिष्ठ मूर्त्या नारायणो नर ऋषिप्रभरप्रशान्तः. नैष्कर्म्य लक्षणमुवाच चचार कर्म यो अद्यापि चास्त ऋषिवर्य निषेविताङ्घ्रिः. इन्द्रो विशङ्क्य ममताम जिकुक्षति कामं युङ्क्त सकलं स बदर्युवाक्यं. गत्वाप्सरो गणं वसन्तु सुमन्तपादैः. स्त्रीप्रेक्षणशुभिरभित्यत् अधन्महिज्ञः. विज्ञाय सकृदमक्रमम् आदिदेवः प्राह प्रहस्य गतविस्मय ये जमानान्. मा वैष्टभो मदनमारुतदेववत्वो गृह्णीदनो बलिमसुन्यमिमं गुरुत्वम्. इत्थं प्रवत्य अवयदे नरदेवदेवः सव्रीडनम्रशिरसः सकर्णं तमूचुः. नैतद्विभो त्वयि परे अविकृते विचित्रं. स्वरामधीर निघरानदपादपत्ने त्वां सेवदां सरकृतां बहवो अन्तरायाः. स्वौगो विलङ्क्य परमं रजतां पदं ते. नान्यस्य बर्हिषि बलीन् तदतः स्ववाहान् दत्ते पदं त्वम् अविदा यदि विघ्नमूर्त्ने. श्रुत्रिकालं गुणमानद जैह्यशैष्ण्यान् अस्मानपार जलदीन् अदितिर्य केचित्. क्रोधस्य यान्ति विपुलस्य वसं पदे विपुलस्य वसं पदे गोर्मज्जन्ति दुश्चरतवश्च वृदोत्सृजन्ति. इति प्रकृणतां देशां स्त्रियो अत्यद्भुतदर्शनाः दर्शयामास शुश्रूषां स्वर्चिताः कुर्वतिर्विभुः. देवानुचरा दृष्ट्वा स्त्रियः श्रीरिव रूपिणी गन्धेन मुमुहुस्तासां रूपौदार्य हतश्रियः. तानाह देवदेवेश प्रणदान् रहसन्निव आसां एकतमां भृङ्त्वम्. आसां एकतमं भृङ्त्वं सवर्णा स्वर्गभूषणाम्. ओमित्यादेशमादाय नत्पादं स्वरवन्तिनः.
ऊर्वशीम् अप्सरश्रेष्ठं पुरस्कृत्य दिवं ययुः इन्द्रायाणं ये सदसि शृण्वतां त्रिदिवौकसाम् ओजर्नारायणं बलं शक्रस्तत्रास विस्मितः हंसस्वरूपी अवदत् अच्युतम् आत्मयोगं दत्तकुमार ऋषभो भगवान् पिता नः विष्णु शिवाय जगतां कलयापतिर्न दीनस्तेन हृदा मदपिता श्रुतयो हयास्ये गुप्ताब्जये मणिलौषधयश्च मात्स्ये क्रोडे हदो तिथिज उत्तरताम्बस क्ष्मां हौर्मे त्रिदो अत्रिरमृतोन्मदने स्ववृष्टे ग्राहात् प्रपन्नमेव इपराजम् अमुञ्चतार्थं संस्तन्वदो अप्तिपतितान् श्रमणान् ऋषिंश्च साक्रं च वित्रवदतस्तमसि प्रविष्टं देवस्त्रियो असुरगृहे पिहिता अनाथा जज्ञे असुरेन्द्रम् अपयाय सदां च सिंहे देवासुरे युधि च दैत्यपदन् सुराते आत्मान्तरेषु भुवनान् यदतात् कलाभिः भूत्पादवामन इमम् अहरत् बले क्ष्मां याञ्छाञ्छलेन समुदात् अदिते सुतेभ्यः नक्षत्रयां अकृतगो गां च त्रिशब्दकृत्वो रामस्तु हैहे कुलाब्जय भार्गवाग्निः स्वाप्तिं वपन्त दशवक्त्रमहन् सलङ्कं सीतापतिर्जयदिलोकमलग्नकीर्तेः लोकमलग्नकीर्तिः भूमेर्भारावधारणाय यदुष्पजन्मा जातकरिष्यति सुरैरपि दुष्कराणि वादिर्विमोहयति यज्ञकृतो अदुदर्हान् सूत्रान् कलौषिति पुचो न्यहनिष्यदन्ते एवं विधानि कर्माणि जन्मानि च जगत्पतेः भूरिणि भूरि यशसो वर्णितानि महापुज इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितां एकादशस्कन्धे चतुर्थोऽध्यायः श्रीहरे नमः शरणं नमः गोपिकाजनस्मरणं गोविन्द गोविन्द अथ पञ्चमोऽध्यायः राजवाच भगवन्तं हरिं प्रायो न भजन्त्याः आत्मवित्तमाः देशम् अशान्तकामानाम् अनिष्टा अभिजितात्मनां चमस उवाच मुखबाहुरुपादिभ्यः पुरुषस्य आश्रमैः सह चत्वारो जज्ञरे वर्णा गुणैर्विप्रादयां पृथक् ये येषां पुरुषं साक्षात् आत्मप्रभुवम् ईश्वरं न भजन्त्य अवजानन्ति स्थानात् पृष्ठः पतन्त्यतः दूरे हरिकथा केचित् दूरे च अच्युतकीर्तनाः स्त्रियसूत्रादयश्चैव दे अनुगम्य भवतृषां विप्रराजन्यवैश्यो च हरे प्राप्ता पदान्तिकं शोधेन जन्मनादापि मुह्यन्त्याम्नायवादिनः कर्मण्यगोविदः स्तप्तः मूर्खः पण्डितमाननः वदन्ति चाडुकान् मूढा यद्यां माध्या गिरोत्सुकाः रजसा घोरसङ्कल्पः कामुकः अहिमन्यवः ताम्बिकामाननः पावः विकसन्त्यच्युतप्रियान् वदन्ति ये अन्योन्यम् उपासितस्त्रियो गृहेषु मैथुन्यफलेषु चाशिषः यजन्त्यसृष्टान् अविधान दक्षिणं वृत्यै परमक्रान्ति पशुनदत्विदः श्रिया विभूत्य अभिजनेन विद्यया त्यागेन रूपेण बलेन कर्मणा जातस्मयेन अन्ततीयः सहेश्वरान् सदो अवमन्यन्ति हरिप्रियान् कलाः सर्वेषु शश्वत् धनुपृत् स्वावस्थितं यदा कमात्मानम् अभीष्टमीश्वरं वेदोपगीतं च न शृण्वते अपुता मनोरथनं प्रवदन्ति वार्तया लोके यवायां विषं मत्यसेवा नित्यास्तु जन्तुर्नहि तत्र चोदना व्यवस्थितिस्तेषु विवाहयज्ञ सुराग्रहीरासु निवृत्तिनिष्ठा धनं च धर्मैकबलं यदो वै
ज्ञानं सविज्ञानम् अनुप्रशान्ति गृहेषु युज्यन्ति कलेवरस्य मृत्युं न पश्यन्ति दुरन्तवीर्यं यद्घ्राणपक्षो विहितः सुरायास्तदा पशुरालपनं न हिंसा एवं व्यवाय प्रजया न रत्या एवं विशुद्धं न विदु स्वधर्मं यत्त्वनेवं विदु असन्तस्तप्तः सदभिमानिनः पशुं गृह्यन्ते विश्रक्तः प्रेत्य खादन्ति ते च तान् तिषन्तः परकायेषु स्वात्मानं हरिमीश्वरं मृदगे साणपन्त्यास्मिन् भक्तस्नेहः पतन्त्यतः ये कैवल्यम् असम्प्राप्ता ये चादिताश्च मूढतां त्रैवर्गिका शैक्षणिका आत्मानं प्रार्थयन्ति ते यद् आत्महनो अशान्त अज्ञाने ज्ञानमानिनः सीदन्त्य अकृतकृत्या वै कालत्वस्तमनुरताः हित्वात्यायासरचिता गृहापत्य सुहृच्छ्रयः तमो विशन्ति अनिच्छन्तो वासुदेव परामुखाः अजवाच कस्मिन् काले स भगवान् किं वर्णः कीदृशो नृभिः नाम्ना वा केन विधिना पूज्यते तदिहोच्यताम् करभाजनोवाच कृतं त्रेधा त्वापरं च खलि इत्येषु केशवः नानावर्णाभिदाकारो नानैव विधिनेज्यते हृदये शुक्लचतुर्बाहुर्जटिलो वल्कलाम्बरः कृष्णार्जुनोपविदाक्षान् बिभ्रद्दण्डकमण्डलो मनुष्यास्तु तथा शान्तनिर्वैरः सुहृदसमः यजन्ति तमसा देवं समेन च तमेन च हंस सुवर्णवैकुण्ठो धर्मयोगेश्वरो अमलः ईश्वर पुरुषाव्यक्तः परमात्मेति गीयते त्रेधायं रक्तवर्णो असौ चतुर्बाहुस्त्रिमेखलः हिरण्यकेशस्त्रय्यात्मा चक्षुवात्युपलक्षणः तं तथा मनुजा देवं सर्वदेवमयं हरिं यजन्ति विद्यया त्रय्या धर्मिष्ठब्रह्मवादिनः विष्णुरक्तपृष्णिगर्भः सर्वदेव उरुक्रमः वृषागभिर्जयन्तश्च उरुघाय इदीर्यते त्वावरे भगवञ्च्यामः पीतवासा निजायुधः त्वावरे भगवन्श्यामः पीतवासा निजायुधः श्रीवत्सादिभिरङ्गैश्च लक्षणरूपलक्षितः तं तथा पुरुषं मत्यां महाराजोपलक्षणं यजन्ति वेदतन्त्राभ्यां परं जिज्ञासवो नृप नमस्ते वासुदेवाय नमः संकर्षणाय च प्रत्युम्नाय निरुक्ताय तुभ्यं भगवते नमः नारायणाय ऋषये पुरुषाय महात्मने विश्वेश्वराय विश्वाय सर्वभूतात्मने नमः इति त्वावरपूर्विश स्तुवन्ति जगदीश्वरम् आनातन्त्रविधानिनः कलाभवि यदा शृणु कृष्णवर्णं तृषा कृष्णं साङ्गोपाङ्गास्त्रपार्षदं यज्ञे सङ्कीर्तनप्राये यजन्ति हि सुमेधसः कृष्णवर्णं तृषा कृष्णं साङ्गोपाङ्गास्त्रपार्षदं यज्ञे सङ्कीर्तनप्राये यजन्ति हि सुमेधसः त्येयं सदा परिभवक्नमभीष्टदोहं तीर्थास्पदं शिवविरिञ्चिनुदं शरण्यं भृत्यार्तिहं प्रणतबालभवाप्तिबोधं वन्दे महापुरुषते चरणारविन्दं त्यक्त्वा सुदस्त्यज सुरेप्सितराज्यलक्ष्मीं धर्मिष्ठ आर्यवचसा यतः तारण्यं मायामृगं तैदन्यप्सितम् अन्वदावत् वन्दे महापुरुषते चरणारविन्दम् एकं युगानुरूपाभ्यां भगवान् युगवर्तिभिः मणितर्युज्यते राजन् श्रेयसाम्येश्वरो हरिः कलिं सभाषयन्त्याद्या गुणज्ञः सारभागिनः यत्र सङ्कीर्तनेनैव सर्वः स्वात्तो अभिलप्यते न ह्यतः परमो लाभो देहिनां प्राप्यतामिह यतो विन्तेत परमं शान्तिं नश्यति संस्कृतिः यदा दिशो प्रजाराजन् खलु इच्छन्ति सम्भवं खलु भविष्यन्ति नारायणपरायणः क्वचिन्महाराज द्रविडस्य च पुरुषः ताम्रवर्णी नदी यत्र
कृतमाला पयस्विनी आविरिच्च महापुण्या प्रदीचिच्च महानदी ये पिबन्ति जलं दासं मनुजा मनुजेश्वर प्राय भक्त भगवती वासुदेव अमलाशयाः देवर्षि भूताप्तं नृणां पितॄणां न किङ्करो नायं ऋणे च राजन् सर्वात्मनाय शरणं शरण्यं गदो मुहुन्तं परिहत्य कर्तं स्वपादमूलं भजतः प्रियस्य त्यक्तान्यभावस्य हरिः परेशः विकर्म यच्छोत्पदितं कथञ्चित् तृणोति सर्वं स्मृति सन्निविष्टः नारदवाच धर्मान् बाहवदा नित्यं श्रुत्वादमिदलेश्वरः जायन्ते यन् मुनीन् प्रीतः स्वोपाध्यायो ह्यपूजयत् तदा अन्तर्तदिरे सिद्धः सर्वलोकस्य पश्यतः राजा धर्मानुपादिष्टन् अवाप परमं गतिं त्वम् अभ्येतान् महाबाहधर्मान् बाहवदान् श्रुतान् आस्थितः श्रद्धया युक्तो नित्सङ्गो यास्यसि परम यवयो खलु ताम्बत्युर्यशसा बोलितं जगत् पुत्रतामहमत् यत्त्वां भगवान् ईश्वरो हरिः दर्शनालिङ्गनालाभिः शयनासनभोजनैः आत्मा वां पाविदः प्रश्ने पुत्रस्नेहं प्रभुर्वधोः वैरणयं नृपतयः शिशुपालपौण्ड्रसाल्वादयो गदिविलासविलोकनात्यैः ध्यायन्त अकृत धियः शयनासनाहतौ तत्साम्यं मापुरनुरक्तधियं पुनक्किं मापत्यबुद्धिम् अकृतः कृष्णे सर्वात्मनीश्वरे माया मनुष्यभावेन भूलेश्वर्ये पर्यव्यये भूभारासुरराजन्य हन्तवे गुप्तये सताम् अवतीर्णस्य निर्वृत्यै यशोलोकं विदन्यते श्रीशुकोवाच एतत् श्रुत्वा महाबाहो वसुदेवो अधिविस्मितः देवकी च महाबाहः जहुदुर्मोहमात्मनः इतिहासमिमं पुण्यं धारयत् यः समाधिभिः समाहितः स विदुयेह समलं ब्रह्मभूयाय कल्पते। इति श्रीमद्भागवते महापुराणे पारमहंस्यसंहितायाम् एकादशस्कन्धे पञ्चमोऽध्यायः श्रीहरये नमः शरणं नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अथ षष्ठाध्यायः श्रीशुकोवाच अथ ब्रह्म आत्मजय देवः प्रचेशैरावृतो अप्यघात् भवश्च भूतभव्येषो ययोः भूतगणैर्वृतः इन्द्रः मरुद्भिर्भगवान् आदित्य वसवो अश्विनौ रघुवा अङ्किरो रुद्रा विश्वे सात्याश्च देवतः गन्धर्वाप्सरसो नागाः सिद्धचारणगुह्यगाः ऋषयः पितरश्चैव स विद्याधरकिन्नराः द्वारकामुपसंचक्मुः सर्वे कृष्णतिदृक्षवः वपुषा येन भगवान् नरलोकमनोरमः यशोविदेन लोकेश सर्वलोकमलापहं दास्यं विप्राजमानायां समृद्धाय महर्षिभिः वचक्षदा अभितप्ताक्षः कृष्णम् अद्भुतदर्शनं स्वर्गद्योनो उपगैर्माल्यश्चादयन्तो यदुत्तमं गीर्भिश्चत्रपदात्ताभिः दुष्टवर्जगदीश्वरं देवावुचुः अदास्मदेनादपदारविन्दं बुद्धीन्द्रियप्राणमनोवचोभिः यच्चिन्त्यते अन्तर्हृदि भावयुक्तैर्मुमुक्षुभिः कर्मं मयोरुपाशात् तन्मायया त्रिगुणया आत्मने तद्विभाव्यं त्यक्तं सुरस्यवसि लुम्पसि तद्गुणस्थः नैदर्भवान् अचित कर्मभिरज्यते वै यस्वे सुखे अव्यवहिते अभिरतो अनवत्यः सुतृणं नदुपदतेत्यं दुराशयानां व्यत्याश्रुतात्ययन दानतप क्रियाभिः सत्यात्मनां ऋषभं देव यशसि प्रवृत्त सत्सत्तया श्रवणसम्प्रदया यदा स्यात् श्यान्नस्तवाङ्घ्रि अशुभासयतु मकेतुः क्षेमाययो मुनिभिरात्र हृदो ह्यमानः यशात्पतिः समविभूतया आत्मवद्भिः व्यूहे अच्युतः समरसः स्वरतिक्रमाय यचिन्त्यते प्रयतपाणिभिरत्वराक्नौ तय्या निरुक्त विधिनेश हविर्विगृहीत्वा
अध्यात्मयोग उदयोगिभिरात्ममायां जिज्ञासुभिः परमबाहवतिः परिष्टः वर्जुष्टयां तपविभुः वनमालयेयं संस्पर्तिनी भगवती प्रतिपत्निवत्सिः यः सुप्रीणिदम् अमुयार्हणम् आददन्नो भूयात् सताङ्क्रि अशुभाशय धूमकेतुः केतुस्त्री विक्रम युधस्त्री पदाको यस्ते भयाभयः करो असुरदेव चम्बोः स्वर्गाय साधुषु कलेषु इतराय भूमन् पादपुनाद भगवन् भजदामहं नः नस्योदघाव इवक्यस्य वशे भवन्ति ब्रह्मादयस्तनुप्रदो मिदुर्हद्यमानाः कालस्य ते प्रकृतिपुरुषयो परस्य संनस्तनोद् चरणः पुरुषोत्तमस्य अस्यास्य हेतुर्हृदयस्थिति संयमानाम् अव्यक्तजीवम् अहदामपि कालमहो स्वयमत्रिनाविर् अखिल अपचये प्रवृत्तः कालो गभीररय उत्तमपुरुषस्त्वं तत्त्वपुमानसमधिकं यया स्ववीर्यं दत्ते महन्तमिव गर्भम् अमोघवीर्यः सोऽयं दयानुगत आत्मन आण्डघोषम् अयं ससर्ज बहिराभरणैरुपेतं तत्तस्तुषश्च जगतस्य भवानदेशो यन्मायुयत्तु गुणविक्रिय योपनीतान् अर्थाञ्जुषन्नपि हृषिकपदे न लिप्तो ये अन्ये स्वत परिहृदादपि विप्यति स्मायावलोक लवदर्शित भावहारि भ्रूमण्डल प्रहितसौहृद मन्द्रसौण्डैः पत्न्यस्तु षोडश सहस्रम् अनङ्गपाणे यस्येन्द्रियं विमुदितं कर्णैर्न विप्यस्तवामृतकदोद् वहस्त्रिलोक्याः पादावणे च सदितः समलानि हन्तुम् आनुश्रवं श्रुतिभिरङ्घ्रिजम् अङ्गसङ्गैस्तीर्थत्वयं शुचिशतस्त उपस्पृशन्ति बादरायणवाच इत्यविष्टो ये विपतिः शेष सदत्रदिर्हरिम् अप्यभाषत गोविन्दं प्रणम्य अम्बरम् आश्रितः ब्रह्मोवाच भूमिर्भारावधाराय पुरा विज्ञापित प्रभो त्वमस्माभिः अशेषात्मंस्त तत्तदैव उपपादितं धर्मस्य स्थापितः सत्सु सत्यसन्देशो वै त्वया कीर्तिश्च दिक्षु विक्षिप्ता सर्वलोकमलाभः अवधीर्य यदुर्वंशे बिभ्रद् रूपमनुत्तमं कर्मनुत्तमवृत्तानि हि हिताय जगतो अकृताः यानि ते चरितानीश मनुष्याः साधवः खलु शृण्वन्त कीर्तयन्तश्च तरिष्यन्त्यञ्च सात्तमः यदुवंशावतीर्णस्य भवतः पुरुषोत्तम शरच्छतं विधीयाय पञ्चविंशाधिकं प्रभो नाथनादे अखिलाधार देवकार्यावशेषितं कुलं च विप्रशापेन नष्टप्रायम् अबुदितं ततस्वधाम परमं विशस्व यदि सन्मन्यसे स लोकपालान् पाहि वैकुण्ठकिङ्करान् शिवहनुवाच अवतारितं येदन्मे एतद् विबुधेश्वर कृतं कार्यमखिलं भूमिर्भारो अवतारितः तदिदं यादवकुलं वीर्यशौर्य श्रियत्वतं लोकं च कुरुक्षेत्र तद्वृत्तं मे वेलयेव महार्णवः यत्संहर्त्य तृप्तानां यदुनाम विपुलं कुलं गन्धस्म्यनेन लोहो अयमुत्पलेन उत्पेलेन विनक्ष्यति इदानीं नाशसारतः कुलस्य त्वजसापतः यास्यामि भवनं ब्रह्मन् येददन्ते दवाणक शिशुकोच इत्युक्तो लोकनाथेन स्वयंभुः प्रणिपत्यतं सहदेव गणैर्देवः स्वधाम समपत्यत आयुधस्यं महोत्पातान् द्वारपत्यं समुत्थितान्
विलोक्य भगवान् आह यदवृत्तान् समागतान्। श्रीभगवानुवाच ये देवेषु महोत्पादा व्युत्तिष्ठन्ति सर्वतः सावस्य न कुलस्यासीत् ब्राह्मणेभ्यो दुरत्ययः न वस्तव्यम् इहास्माभिर्जिजीविषुभिरार्यकाः प्रभासम सुमहत्पुण्यं यास्यामो अद्यैव माचरम यत्र स्नात्वा दक्षसापात् गृहीतो यक्ष्मणोडुराट् विमुक्त किल्बिषान् सद्यो भेजे भूयः कलोदयं वयं च तस्मिन् आप्लुत्य तर्पयित्वा पितॄन् सुरान् भोजयित्वोषिजो विप्रान् नानागुणवदान्तसा देशदानानि पात्रेषु श्रद्धयोक्त्वा महान्ति वै भजनानि तरिष्यामो दानैर्नौर्भिरिवार्णवम्। शिशुवाच एवं भगवता आदिष्टा यादवा पुरनन्तन कान्तं कृतयस्तेत्तम स्यन्तनान् समयुयुजन् तान्निरीक्षत्वा राजन् सत्त्वः भगवतोदितं दृष्ट्वा हरिष्टानि घोराणिः नित्यं कृष्णमानुव्रतः विविक्तोपसङ्गम्य जगताम् ईश्वरेश्वरं प्रणम्य सरसा पादौ प्राञ्जलिस्तमभाषत। उद्वाच देवदेवेश योगेश पुण्यश्रवणकीर्तन संहृत्यैतत् कुलं नूनं लोहं सन्त्यक्ष्यते भवान् विप्रशापं समत्वापि प्रत्यहन् यदीश्वरः नाहं तवाङ्घ्रिकमलं शरणार्थमपि केशव त्यक्तुं समुत्सहे नादस्वतामर्णय मामपि दविक्रीडितं कृष्ण दृढं परममङ्गलम्। कर्णपीयूषम् आस्वाद्य त्यजत् अन्यस्पृहं जनः शय्यासनाडनस्तान् क्रीडासनादिषु कदं त्वां प्रेमात्मानं वयं भक्तास्त्यजेमहि त्वयोपभुक्तश्रगन्धवासो अलङ्कारचर्चिताः उच्छिष्टभोजनो दासस्तव मायां जयेमहि वादरशनाय ऋषय श्रमणोत्तमन्तिनः ब्रह्म किन्तां ये यान्ति शान्तः सन्न्यासिनो अमलः वयं तिह महायोगिनः भ्रमन्तः कर्मवत्मसु त्वद्वार्तयां परिश्यामस्तावगिर्दुस्तरं तमः स्मरन्तः कीर्तयन्तस्ते वृदानि गदितानि वच गत्यस्मितेक्षणक्ष्वेलि यन्त्रुलोकविडम्बनं। शिशुवाच एवं विज्ञापितो राजन् भगवान् देवकी सुतः एकान्तिनं प्रियं भृत्यम् उत्तमं समाभाषत। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादशस्कन्धे षष्ठोऽध्यायः। श्रीहरे नमः शर्मश्री नमः गोपिकार्जुनस्मरणं गोविन्द गोविन्द। अथ सप्तमोऽध्यायः। श्रीभगवानुवाच यथा तमां महाभाग तच्चिकीर्षितमेव मे ब्रह्मा बहो लोहबालः स्वार्वासं मे अभिकाङ्क्षिणः मया निष्पादितं यत्र देवकार्यमशेषतः यदत्तम् अवतीर्णो अहम् अंशेन ब्राह्मणार्तिदः कुलं वैशापनिर्दग्धं नङ्क्ष्यन्त्यन्योन्यं विग्रहात् समुद्रसप्तमे अह्न्येदां पुरीं च प्लावयिष्यति यस्य वायं मया त्यक्तो लोह अयं नष्टमङ्गलः भविष्यत्यचिरात् साधुः कलिनापि निराकृतः न वस्तव्यं त्वयैवेह मया त्यक्ते महीतले जन अधर्मरुचिर्भत्र भविष्यति खलु युगे त्वं तु सर्वं परित्यज्य स्नेहे स्वजनबन्धुषु मय्यावेश्य मनः सम्यक् समतृक् विचरस्वगाम् एदं मनसा वाचः चक्षुर्म्यां श्रवणादिभिः न स्वरं गृह्यमाणं च वित्तिः माया मनोमयं पुंस अयुक्तस्य नानर्थः ब्रह्मः स गुणदोषभाक् कर्माकर्म विकर्मेधिः गुणदोषधियो अभिधा तस्मात् युक्तेन्द्रियक्रामो युक्तचित्त इदं जगत् आत्मनिक्षस्व विदधम् आत्मानं मय्यधीश्वरे ज्ञानविज्ञान संयुक्त आत्मबोधः शरीरिणम् आत्मानुभवदुष्टात्मा नान्तरायेण विहन्यसे दोषबुद्ध्यो भयादीदो
निषेधान्न निवर्तते गुणबुद्ध्यच्च विहितमन्न करोति यथाल्पकः सर्वबोधसुहृशान्त ज्ञानविज्ञाननिश्चयः पश्यन् मदात्मकं विश्वं न विपद्येत वै पुनः। श्रीशुकोवाच इत्यादिष्टो भगवता महाबाहवदो नृपः उत्तम प्रणिपत्याः तत्त्वजिज्ञासुरच्युतम् उत्तमवाच योगेश योगविन्यास योगसम्भवनिश्चयसाय मे प्रोक्तस्त्यागः संन्यासलक्षणः त्यागाय दुष्करो भूमन् कामानं विषयात्मभिः सुतरां त्वयि सर्वात्मन् अभक्तिरिति मे मतिः सर्वात्मन्नभक्तिरिति मे मतिः सोऽहं ममाहमिति मूढमतिर्विहाड तन्मायया विरचितात्मनि सानुपन्ते तत्त्वञ्जसा निगदितं भवदा यदाहं संसाधयामि भगवन् अनुसादि बुभृत्यं सत्यसिद्धे स्वदृश आत्मनो अन्यं भक्तारमेश विबुधेष्वपि नानुचक्षे सर्वे विमोहितधियस्तव मायये मे ब्रह्मादयस्तनुप्रदो बहिरत्तभावाः तस्माद्भवन्तम् अनवत्यम् अनन्तपारं सर्वक्तिम् ईश्वरम् अकुण्ठविकुण्ठधिष्ण्यं निर्विन्नधीरहं वृजिनाभिदप्तो नारायणं नरसकं शरणं प्रपद्ये श्रीभगवानुवाच प्रायेण मनुजा लोके लोकतत्त्वविचक्षणाः समुत्तरन्ति ह्यात्मानम् आत्मनैव अशुभाशयात् आत्मनो गुरुरात्मैव पुरुषस्य विशेषतः यत् प्रत्यक्षानुमानाभ्यां श्रेयो असौ अनुविन्तते। पुरुषत्वं च मां धीरः सांख्ययोः विशारदाः अविस्तारं प्रपश्यन्ति सर्वशक्ति उपभ्रमितम् एकत्रिचतुष्पादो बहुपादस्तथा पतः बह्व्य सन्ति परसृष्टास्तासां मे पौरुषी प्रिया अत्र मम अर्घयन्त्यत्ता युक्ता हेतुभिरीश्वरं गृह्यमाणैर्गुणैर्लिङ्गैर् अग्राह्यम् अनुमानतः अत्राबुदाहरन्तिमिमं वीतिकासं पुरातनम् अत्राबुदाहरन्तिं वीतिकासं पुरातनम् अवधूतस्य संवादं यदुरमिततेजसः अवधूतं त्वचं कश्चित् चरन्तम् अवधूपयं कविं निरीक्ष्य तरुणं यदुः प्रपृच्छ धर्मवित् यदुर्वाच कुतः ब्रह्मन् अहर्तुः स्वविशारदा यामासात्य भवं लोहं विद्वांश्चरति बालवत् प्रायो धर्मार्थकामेषु विवित्सायां च मानवः हेतुनैव समीहन्ते आयुषो यशस्श्रियः त्वं तु कल्पः कविर्दक्षः सुभगः अमृतभाषणः न कर्ता नेहसे किञ्चित् जडोन्मत्तपिशाचवत् जनेषु दह्यमानेषु कामलोभदवाग्निना न दप्यसाक्षिणा मुक्तो गङ्गाम्बस्त इव द्विपः त्वं हि नः पृच्छतं ब्रह्मन् आत्मन्यानन्तकारणं ब्रूहि स्पर्शविहीनस्य भवद केवलात्मनः। श्रीभगवानुवाच यदनैव महाबाहो ब्रह्मण्येन सुमेधसा भ्रष्टसभाजितः प्राह प्रश्रया वणदं त्वजः। ब्राह्मणोवाच सन्ति मे गुरवो राजन् बहवो बुद्ध्युपवासिताः यदा बुद्धिमुपादाय मुक्तो अडामीह तान् शृणु। पृथिवी वायुराकाशम् आपो अग्निश्चन्द्रमा रविः कपोदो अजगर सिन्धुः पतङ्को मधुकृत् गजः मधुहा हरिणो मीनः पिङ्गला कुररो अर्भुगः कुमारी सरकृत् सर्व ऊर्णनाभिः सुपेशकृत् एते मे गुरवो चतुर्विंशतिराश्रिताः शिक्षावृत्तिभिर्येतेषाम् अन्वशिक्षं विहात्मनः यदनुशिक्षामि यदा वा नाहुषात्मज तत्तथा पुरुषव्याघ्रनिबोध कर्यामि ते
बोधिराक्रम्यमाणो अपि धीरो दैववशानुगैः तद्विद्वान् चलेन् मार्गात् अन्वशिक्षं शिरेर्व्रतम् शश्वत् परार्थ सर्वैः परार्थैकान्तसम्भवः साधु शिक्षेद् बुद्धो नखशिष्ये परात्मदाहम् प्राणविद्यैव सन्दुष्यन् मुनिर्नैवेन्द्रियप्रियः ज्ञानं यदा न नश्येदः नाविहीज्येद वाङ्मनः विषयेष्वाविशन् योगी नानाधर्मेषु सर्वतः गुणदोषव्यभेदात्मा न विसज्येद वायुवत् पार्थिवेष्विह देहेषु प्रविष्टस्तद् गुणाश्रयः गुणैर्न युज्यते योगी गन्धर्वायुरिवात्मदृक् अन्तर्हितश्च स्तरजङ्गमेषु ब्रह्मात्मभावेन समन्वयेन व्याप्त्याव्यवच्छेदम् असङ्गमात्मनो मुनिर्नभस्त्वं वेदस्य भावयेत् तेजो अवन्नमयैर्भावैर्मेघात्यैर्वायुनेरितैः न स्पृश्यते नभस्तत्तत् कालसृष्टैर्गुणैः स्पुमान् स्वच्छः प्रकृतितः स्निग्धो माधुर्यस्थितपूर्णां मुनिः पुणात्यपां मित्रं ईक्षोभस्पर्शकीर्तनैः तेजस्वी तपसा दीप्तः दुर्दशोदरवाचनः सर्वपक्षाभियुक्तात्मः नादत्ते मलम् अग्निवत् क्वचिच्छन्न क्वचित् स्पष्टः उपास्यस्य इच्छताम् मुङ्क्ते सर्वत्र तातॄणां दहन् प्राहुत्तराशुभम् स्वमायया सृष्टमिदं सदसल्लक्षणं विभुः प्रविष्ट येदेः तत्तत् स्वरूपो अग्निरिवैदसि विसर्गात्यः श्मशानान्ता भावदेहस्य नात्मनः कलानामिव चन्द्रस्य कालेन व्यक्तवत्मनः कालेन ह्योगवेगेन बोधानं प्रभवाप्ययुः नित्यावपि न दृश्येते आत्मनो अग्निर्यथार्चिषां गुणैर्गुणान् उपादत्ते यदा कालं विमुञ्चति न देशो युज्यते योगी गोभिर्गा इव गोपतिः वत्यते स्वेन वेदेन व्यक्तिस्त इव तद्गतः लक्ष्यते स्थूलं मदिभिरात्मा चावस्थितो अर्कवत् आदिस्नेहः प्रसङ्गो वा कर्तव्यः क्वापि केनचित् कुर्वन् विन्तेद सन्तापं कबोध इव दीनदीः कबोध कश्चनारण्ये कदनीडो वनस्पतौ कबोत्यां भार्यया सात्तमुवास कतिचित् समाः कबोधो स्नेहगुणितहृदयो गृहधर्मिण्यो दृष्ट्यङ्गमङ्गेन बुद्धिं बुद्ध्या भवन्तदुः शय्यासनाडनस्थान वार्ता क्रीडा आसनादिकं मेदिनीभूय विश्रप्तव चेरदुर्वणराजेषु यं यं वाञ्छति सा रजंस्तदर्पयन्त अनुकम्पिता तं तं समनयत् कामं कृच्छेन आप्याजितेन्द्रियः कबोधि प्रथमं गर्भं गृह्णति काल आहते अण्डानि शुशवे नीडे स्वपत्योः सन्निधौ सति तेषु काले व्यजायन्त अशिदा अवयवा हरेः शक्तिर्दुर्विभाव्याभिः कोमलाङ्गधनुर्हः प्रजा बुभूषदुः प्रीतौ दम्पतिः पुत्रवत्सलौ शृण्वन्तौ क्वचितं दासं निर्वृतः कलभाषितैः तासां पदत्रहे सुस्पर्शैः गोजितैर्मुक्तौ चेष्टितैः प्रद्युद्गमैर् अधीनानां पितरौ मुदमावधुः स्नेहानुबद्धहृदयौ अन्योन्यं विष्णुमायः विमोहितौ धियो शिशुन् बुभुषदुः प्रजाः एकदा जग्मधुस्तासाम् अन्नार्थं तौ कुटुम्बिनौ परितकानने तस्मिन् अर्थिनौ चेरदुश्चरं दृष्ट्वा तां लौक्तकः कश्चित् यदृच्छादो वनेश्वरः जगृहे जालमादत्य चरतः स्वालयान्तिके।
कबोधश्च कबोधि च प्रजापोषे सदोत्सुकौ वधोः पोषणमादायः स्वनीडम् उपजग्मतुः कबोधि स्वात्मजान् वीक्ष्य बालकान् चारसम्प्रदान् तान् अप्यतावत् कोशन्ति क्रोशदो पृषदुःखिता सा सर्वस्नेहकुणिता दीनचित्ता अजमाय्या स्वयं चापत्यत च बत्तान् पश्यन्त्यपस्मृतिः कबोधश्चात्मजान् बत्तान् आत्मनो अप्यधिकान् प्रियान् भार्यां चात्मसमं दीनो विरलाभादिदुःखितः अहो मे पश्यतापायम् अल्पपुण्यस्य दुर्मतेः अतृप्तस्य अकृतार्थस्य गृहस्त्रैवर्गिको हतः अणुरूपाणुगुणा च यस्य मे पतिदेवता संजय गृहे मां सन्त्यज्य पुत्रस्पर्यादि साधुभिः सोऽहं सूयन्ये गृहे दीनो मृदतारो मृतप्रजः त्यजे विषये किमर्थं वः विदुरो दुःखजीवितः तां सदैव आवृतचिग्भिर्मृत्युग्रस्तान् विशेषतः स्वयं च कृपणः शिक्षु पश्यन् अप्याबुधो अवदत् तं लत्वा लुप्तकः क्रूरः कबोधं गृहमेदिनम् कबोधगान् कबोधिं च सिद्धार्थः प्रयो गृहम् एवं कुडुम्ब्य शान्तात्मा त्वन्तरामः पदत्रिवत् वृष्णन् कुटुम्बं कृपणः साणुपन्तो अवसीदति ये प्राप्य मानुषं लोकं मुक्तिद्वारम् अपाव्रतं गृहेषु ककवत् सक्तस्तमारूढच्युतं विदुः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां एकादशस्कन्धे सप्तमोऽध्यायः श्रीहरिनमः गोपिकाचरणस्मरणं गोविन्द गोविन्द। अथाष्टमोऽध्यायः ब्राह्मणोवाच सुखमैन्द्रियकं राजन् स्वर्गे नरक एव च देहिनां यत् यदा दुःखं तस्मान् यच्छेत् तद्भुतः रासं सुभ्रष्टं विरसं महान्तं स्तोहमेव वा यदृच्छैव आबुदितं प्रसेदाजकरो अक्रियः सयिदाहानि पूर्णिः निराहार अनुपक्रमः यदि नो नमेत् रासो महाहिरिव दुष्टभुक् ओजसः बलयुधं विप्रत् देहम् अहर्मुखं सयानो वेदनत्रश्च नेहदेन्द्रियवानपि मुनिः प्रसन्नगम्भीरो निर्विगाह्यो दुरत्ययः अनन्तबारो शक्षोप्यः स्तिमितोद युवार्णवः समृद्धकामो हि न वा नारायणपरो मुनिः नोत्सर्पेदन्न शुष्येते सरिद्रिव सागरः दृष्ट्वा स्त्रियं देवमायं तद्भावे अजितेन्द्रियः प्रलोभितः पतन्त्यन्ये तमस्यक्तं पतङ्गवत् योषित् हिरण्यं वरणाम्बर आदिद्रव्येषु मायारचितेषु मूढः प्रलोभितात्मा यवोहबुद्ध्या पतङ्गवन्नश्यति नष्टदृष्टिः स्तोकं प्रसिग्रसेत् ग्रासं देहो वर्तेत यावदा ग्रहान् अहिंसन् आदिष्टेत् वृत्तिं मातुगरिम मुनिः अणुप्यश्च महत्यश्च शास्त्रेभ्य कुशलो नरः सर्वतः सारमादत्यात् पुष्पेभ्यैव षट्पथः सायन्तनं स्वस्तनं वा न सङ्गृह्णीत भिक्षितं पाणिपात्रोदरामत्रो अक्षिकेव न सङ्गृही सायन्तनं स्वस्तनं वा न सङ्गृह्णीत भिक्षुकः भक्षिका इव सङ्गृह्णन् सहदेन विनश्यतिः पदापि युवतिं भिक्षुर्न स्पृशेत् आरवीम् अपि स्पृशन् करिव बध्यते करिण्या अङ्गसङ्गतः नादिगच्छत् स्तयं प्राज्ञः गर्ह्यचिन्न मृत्युमात्मनः पडादिभिः सहन्यतः गजैरन्ये गजो यदा न देयं न वाक्यं च लुप्तैर्यत् दुःखसञ्चितं भुङ्क्ते तदपि तच्चान्यो मधुहेवार्तविन्मधु सुदुःखोपार्जितैर्वित्तिराशासानां गृहाशिषः मधुहेवाकृतो भुङ्क्ते यदिर्वै गृहमेदिनाम ग्राम्यकेदं न शृणुयात् यदिर्वनचर क्वचित् चिक्षेद हरणात् बद्धान् बृहयो गीतं मोहितात्
नृत्यवादित्रगीतानि जुषणग्राम्याणि योषिताम् आसं क्रीडनखो अस्य ऋष्यशृङ्गो मृगीसुतः जिह्वया प्रमादिन्या जनो रसविमोहितः मृत्युमृच्छत्यसद्बुद्धिर्मीनस्तु बलिशर्यत इन्द्रियाणि जयन्त्याशु निराहार मनीषिरिणः वर्जयत्वरसनं तन्निरन्नस्य वर्तते तावन् जितेन्द्रियो न स्यात् विजितान्येन्द्रिय पुमान् न जयत रसनं यावज्जितं सर्वं जिते रसे पिङ्गला नाम वेश्या आसीत् विदेहनगरे पुरा तस्य मे शिक्षितं किञ्चिन्निबोध द्रुवणतनः सा सैरञ्जे कथा कान्तं सङ्केत उपनेष्यति अभूतकाले बहिर्द्वारे बिभ्रति रूपमुत्तमं मार्ग आगच्छतो वीक्षः पुरुषान् पुरुषशव तान् शुल्कदान् वित्तवतः कान्तान् मेने अर्थकामुकाः आगतेष्व अभयादेषु स सङ्केतो उपजीविनी अप्यन्यो वित्तवान् को अपि मामुपैष्यति भूरितः एवं दुराशया तस्तनित्रा त्वार्यफलम्पदी निर्गच्छन्ति प्रविशति निषेधं समपत्तित दस्या वित्तशाया शिष्यत् वक्त्राया दीनचेतसः निर्वेदपरमो जग्ने चिन्ताहेतुः सुगावहः तस्य निर्विण्णचित्ताय गीतं शृणु यदा मम निर्वेद आशापाषाणं पुरुषस्य यदा ह्यर्षिः न ह्यङ्गजात् निर्वेदो देहपन्तं जिहासति यदा विज्ञानरहितो मनुजो ममदं तप पिङ्गलोवाच अहो मे मोहविदतिं पश्यता अभिजितात्मनः या गान्तात् असदः कामयेन बालिशा सन्तं समीपे रमणं रतिप्रदं वित्तप्रदं नित्यमिमं विहाय अहामदं दुःखभयादिशोक मोहप्रदं तुच्छमहं भजे अज्ञा अहो मया आत्मफलितापितो वृता साङ्गत्यवृत्त्या अधिविगह्यवार्तया स्त्रैणान्नरात् यातदृशो अनुशोच्यान् क्रीडेन वेत्तं रतिम् आत्मनेच्छति यदस्तिभिर्निर्मितवंशवंश्य स्तूणं त्वचा रोमनखैः पिनत्तं शरन्नवद्वारम् आहारं येदत् विन्मूत्रपूर्णं मधुवैदिकान्या विदेहानां पुरैष्यस्मिन् अहं एकैव मूढतीः यान्यमिच्छन्त्यसत्यस्मात् आत्मदात् काममच्युतात् सुहृत्भ्रष्टतमो नाद आत्मा चायं शरीरिणं तं विक्रिय आत्मनैवाहं रमे अनेन यथा रमः कियत् प्रियन्ते व्यभजन् कामयः कामदा नराः आत्यन्तवन्तो बाध्यायां देवा वा कालवितृताः नूनं मे भगवान् प्रीतो विष्णुकेनापि कर्मणः निर्वेदो अयं दुराशाय यन्मे जातः सुगावहः मैवं स्युर्मन्दवाक्यः क्लेशः निर्वेदहेतवः येन अनुबन्धं निर्हत्य पुरुषः समवृच्छति देवनोपकृतम् आदाय शिरसा ग्राम्यसङ्कटः त्यक्त्वा दुराशः शरणं त्यजामि तमधीश्वरं सन्तुष्टः शतदत्येतत् यथा लाभेन जीवति विहरां यमुने वाहम् आत्मना रमणेन हवै संसारकोपे फलितं विषये मुषिते क्षणं ग्रस्तं कालाहीना आत्मानं को अन्यस्त्रादुं मदीश्वरः आत्मैव ख्यात्मनो गुप्तः निर्विद्येत यदा अखिलात् अप्रमत्त इदं पश्येत् ग्रस्तं कालाहीना जगत् ब्राह्मण उवाच एवं व्यवसितं मदिर्दुराशां कान्तदर्शजां चित्वोपशमम् आस्ताय शय्याम् उपविवेश सा आशा हि परमं दुःखं नैराश्यं परमं सुखं यथा सञ्चित्य कान्ताशां सुखं सुष्पाप पिङ्गला
सुगम सुष्मापिंगला इति श्रीमद्भागवते महापुराणे संहितायाम् एकादशस्कन्धे अष्टमोऽध्यायः अदनवमोऽध्यायः। ब्राह्मणोवाच परिग्रहो हि दुःखाय यत् यत्प्रियतमं नृणाम् अनन्तं सुखमाप्नोति तद्विद्वान् यस्त्वकिञ्चनः सामिषं कुररं जक्नुर्परिणो ये निरामिषः तथामिषं परित्यज्य स सुखं समविन्दते। न मे मान अपमानवस्तो न चिन्ता गेहपुत्रीणाम् आत्मक्रीडा आत्मरतिर्विचरामीह बालवत् पापेव चिन्तया मुक्तो परमानन्त आप्लुतौ यो विमुक्तो जडो बालो यो गुणेभ्यः परं गतः क्वचित् कुमारी स्वात्मानं वृणानान् गृहमागतान् स्वयं तान् अर्हयामास क्वाभिः यादेषु बन्धुषु देशम् अप्यपहारार्थं शालिन्यरहसि पार्थिव अवक्रन्त्या प्रभोष्टस्तश्चक्रुः सङ्गा स्वनं महत् स तज्जुगुप्सितं मत्वा महति विडततः पवञ्चैकैकसः सङ्गान् दौतो पाण्ड्योरशेषयत् उभयोरभ्यभूत् शैवक्नन्त्यः स्म सङ्गयोः तत्राप्येकं निरपिदत् एकस्मान्नाभवत् त्वनिः अन्वशिक्षमिमं तस्य उपदेशमरिन्तम् लोकान् अनुचरन्नेतान् लोकतत्त्वविवित्सया वासे बहुनं कलहो भवेत् वार्ता त्वयोरपि एक एव चरेतस्मात् कुमार्यैव कङ्कणः मन एकत्र संयुज्याजितश्वासो जितासनः वैराग्याभ्यास योगेन त्रियमाणम् अदन्त्रितः यस्मिन् मनो लप्तपथं यथेत शनैः शनिर्मुञ्चति कर्मरेणुन् सत्त्वेन वृत्तेन दशन् अजस्तमश्च विदूय निर्वाणं वैत्यनिन्तनम् तदैवम् आत्मन्य अवरुद्धचित्तो न वेद किञ्चित् बहिरन्तरं वा एतेषु कारुण्यपतिमभ्रजन्तं विशौ गतात्मा न ततर्ष पार्श्वे एकचार्यनिषेध स्यात् अप्रमत्तो गुहाशयः आलक्ष्यमाण आचार्य मुनिरेखो अल्पभाषणः गृहारम्भो अतिदुःखाय योगुलश्च अत्रुवात्मनः सर्वपरकृतं भस्म प्रविश्य सुखमेदते एको नारायणो देवः पूर्वसृष्टं स्वमायया संहृत्य कालकलया कल्पान्त इदमीश्वरः एक एव अद्वितीयो अहवद् आत्माधारो अखिलाशयः कालेन आत्मा अनुभावेन साम्यं निधासु शक्तिषु सत्त्वादिषु आदिपुरुषः प्रधानपुरुषेश्वरः परावरणं परम अस्तेः कैवल्यसंहितः केवल अनुभव अनन्तसन्दोहो निरुपाधिकः केवल आत्मानुभावेन स्वमायां त्रिगुणात्मिकां संक्षोभयन् सुजत्यादौ तया सूत्रमदिन्तमः तामहस्त्रिगुणव्यक्तिं सुजन्त्यं विश्वदोमुखम् यस्मिन् प्रोतमिदं विश्वं येन संसरदे पुमान् यदोर्नाभिहृदयादूर्णां सन्तद्य वक्तृतः तया विहृत्य भूयस्तां प्रसत्येवं महेश्वरः यत्र यत्र मनोदेहि तारयत् सकलमधिया स्नेहात् द्वेषात् भयात् वापि यादिः तत्तत् स्वरूपतां कीडपेशश्रुतं ध्यायन् कुट्यां देन प्रवेशितः यादि तत्सात्मतां राजन् पूर्वरूपम् असन्त्यजन् एवं गुरुभ्य एतेभ्यः येषा मे शिक्षिता मतिः स्वात्मोपशिक्षितां बुद्धिं शृणु मे वदतः प्रभो देहो गुरुर्मम विरक्तिर्विवेकहेतुर्बिभ्रत् स्म सात्वनिधनं सदाच्युतर्कम् तत्त्वान्यनेन विमृशामि यदा तथापि पारक्यमित्यवसितो विचराम्यसङ्गः जायत्मजात् पशुभृत्य गृहाप्तवर्गान् पुष्णाति यत्प्रियं चिकीर्षुतया विधन्वन् स्वान्ते सकृत समवरुद्धन स देह सुष्पास्य बीजम् अवसीदति वृक्षधर्मः जिह्वैगतो अमुम् अपकर्षति गर्हितश्च शिष्णो अन्यतस्तकुदरं श्रवणं कुतश्चित् प्राणो
चपलतृक् क्वच कर्मशक्तिर्बह्व्यः सपत्न्यः इह गेहपतिं लुनन्ति स्वस्वा पुराणिं विविधान् यचयाम् आत्मशक्त्या वृक्षान् सरीसृप पशून् गगतं समत्स्यान् दैस्तरादुष्टहृदय पुरुषमभिधाय ब्रह्मावलोकदर्शनं मुदमापदेवः लब्ध्वा सुदुर्लभमिदं बहुसम्भवान्ते मानुष्यमर्थदम् अनित्यमभिह धीरः दूर्णं यदेदन्न पदेत् अणुमृत्यु यावन् निश्चयसाय विषय खलु सर्वदा स्यात् एवं सञ्जातवैराग्यो विज्ञानालोकव्यात्मनि विचरामि महिमेतां मुक्तसङ्गो अणहङ्कृतिः न ह्येकस्मात् गुरुज्ञानं सुस्थिरं स्यात् सुपुष्कलं ब्रह्म इदत्त अद्वितीयं वै गीयते बहुदर्शिभिः श्रीभगवानुवाच एतत्त्वा स यदं विप्रस्तमामन्त्र्य गभीरधिः वन्त्युताप्यर्थितो अतितो राज्ञा ययो प्रीतो यदा कथम् अवधूतवचः श्रुत्वा पूर्वेशं नः स पूर्वजः सर्वसङ्गविनिर्मुक्तः समचित्तो बभूवः। श्रीमद्भागवते महापुराणे पारमहंससंहितायां एकादशस्कन्धे नवमोऽध्यायः श्रीहरिर्मिषर्मिषर्मिः गोपिकाजीवनस्मरणं गोविन्द गोविन्द। अथ दशमोऽध्यायः। श्रीभगवानुवाच मयोदितेषु अवहितः स्वधर्मेषु मदाश्रयः वर्णाश्रमकुलाचार अहमात्मा समाचरेत् अन्वीक्षेद विशुद्धात्मा देहिनां विषयात्मनां गुणेषु तत्त्वज्ञानेन सर्वारम्भ विपर्ययम् सुप्तस्य विषयालोको जायतोन्मनोरथः नानात्मकत्वात् विपुलस्तदा वेदात्मदीर्गुणैः निवृत्तं कर्म सेवेदः प्रवृत्तं मत्परस्त्यजेत् जिज्ञासायां सम्प्रवृत्तो न त्रियत् कर्मचोदनाम् यमाम् अभिक्ष्णं सेवेद नियमान् मत्पर क्वचित् अदभिज्ञं गुरुं सन्तम् उपासीद मतात्मकम् अमान्यवत्सरो दक्षो निर्ममो दृढसुहृदः असत्पर अर्थजिज्ञासुर् अनसूयुरमोघवाक् जायापत्यगृहक्षेत्र स्वजन द्रविणादिषु उदासीन समं पश्यन् सर्वेषु अर्थं विवात्मनः विलक्षणस्थूलसूक्ष्मात् देहादात्मेक्षिता स्वदृक् यदाग्निदारुणो दाह्यात् दाहुवान्यः प्रकाशकः निरोधोत्पत्त्यनुबृहन्नानात्वं तत्कृतान् गुणान् अन्धप्रविष्ट आदत्तः एवं देहगुणान् परः यो असौ गुणैर्विरचितः देहो अयं पुरुषस्य हि संसारस्तन्निबन्तो अयं पुंसः वित्तचितात्मनः तस्मान् जिज्ञासया आत्मानम् आत्मस्थं केवलं परं सङ्गम्य निरसेत् एतत् वस्तुबुद्धिं यदाक्रमम् आचार्य अरणिरात्य स्यादन्ते वा अस्युत्तरारणिः तत्सन्तानं प्रवचनं विद्यासन्धिः सुखावहः वैशारथि सादि विशुद्धबुद्धिर्दुनोति मायां गुणसम्प्रसूदाम् गुणां च सन्तह्य यथात्ममेतत् स्वयं च साम्यत्यसमित् यदाग्निः आदेशं कर्म कर्तॄणां भक्तॄणां सुखदुःखयोः नानात्वमत नित्यत्वं लोककालागमात्मनां मन्यसे सर्वपापानां संस्थाह्योत्पत्तिः यथा तत्तथा कृतिपेतेन जायते विद्यते चदिः एवमप्यङ्ग सर्वेषां देहिनां देहयोगतः काल अवयवतः सन्ति भावा जन्मादयो असकृत् अत्रापि कर्मणां कर्तुम् अस्वातन्त्र्यं च लक्ष्यते भक्तश्च दुःखसुखयोः कोन्वर्तो विवशं भजेत् न देहिनां सुखं किञ्चित् विद्यते विदुषामपि तदा च दुःखमूढानाम यदा अहङ्करणं परम यदि प्रत्ययं विघातं च जानन्ति सुखदुःखयोः दे अप्यत्तन विदुर्योगं मृत्युर्न प्रभवेत् यथा कोन्वर्त सुखयत्येनं कामो वा मृत्युरन्तिके आघातं नियमनस्य वत्यस्यैव न दुष्टितः सृजं च दुष्टवत् दुष्टं स्पर्धासूयात्
स्पत्तासूयात्ययव्ययैः अन्तराय कामत्वात् कृषिवच्चापि निष्फलम् अन्तराय अभिहतो यदि धर्मः स्वनुष्ठितः तेन अभिनिर्जितं स्थानं यदा गच्छति तच्छृणु। यष्टेह देवता व्यक्तिः स्वर्लोकं याति याक्तिकैः वञ्चेत देववत् तत्र भोगान् दिव्यान् निजार्चितान् स्वपुण्योपचिते सुप्रे विमानः उपगीयते गन्धर्वैर्विहरन् मध्ये देवीनां हृत्यवेशतृक् स्त्रीभिः कामखयानेन किङ्किणीचालमालिना क्रीडन्न वेदात्मपादं सुराक्रीडेषु निवृतः तावत् प्रमोदते स्वर्गे यावत् पुण्यं समाप्यते क्षीणपुण्यः पदत्यार्वाक् अनिच्छन् कालचालितः यत्तधर्मरत सङ्गादसुदां वाजितेन्द्रियः कामात्मा कृपणो लप्तः श्रेयिणो भूतविहिंसकः पशून् अविधिना आलप्य वेदभूतगणान् प्रजयन् नरकान् अवसर्जन्तुर्गत्वा यत्युल्पन्नं तमः कर्माणि दुःखतर्काणि कुर्वन् देहेन दैः पुनः देहम् अपचिते तत्र किं सुखं मर्त्यधर्मिणः लोकानां लोकपालानां मद्भयं कल्पजीविनां ब्रह्मणो अपि भयं मत्तः त्रिपरात्परायुषः गुणाः सृजन्ति कर्माणि गुणो अनुसृजते गुणान् जीवस्तु गुणसंयुक्तो भुङ्क्ते कर्मफलान्यसौ यावत् स्यात् गुणवैषम्यं तावन्नानात्वम् आत्मनः नानात्वम् आत्मनो यावत् पारतन्त्र्यं तदैव हि यावत् अस्य अस्वतन्त्रत्वं दावदीश्वरदो वयं ययदत् समुपासीरंस्ते मुह्यन्ति सुचार्पितः काल आत्मा आहुतो अहमो लोकः स्वभावो धर्म एव च यदि मां बहुधा प्राहुर्गुणव्यधिकरे सति उतोवाच गुणेषु वर्तमानो अपि देहचेष्प अनपावृतः गुणेन बध्यते देहि बध्यते वा कथं पिपो कथं वर्तेत विहरेत् कैर्वा न्यायेत लक्षणैः किं पुञ्चितोद यशुचेच्छैदासीत् यादि वा एतदच्युत मे ब्रूहि प्रश्नं प्रश्नपिताम्बर नित्यमुक्तो नित्यपत्त एक एवेदि मे भ्रमः। इति श्रीमद्भागवते महापुराणपारमहंस्यां एकादशस्कन्धे बहुदुत्तमसंवादे दशमोऽध्यायः। श्री हरिर्मश्वरनमः गोपिकागोविन्द। अदेकादशाध्यायः। श्रीभगवानुवाच भक्तमुक्त यदि व्याख्या गुणधर्मेण वस्तुतः गुणस्य मायामूलत्वान्न मे मोक्षो न बन्धनं शोकमोहो सुखं दुःखं देहापत्तिश्च माययः स्वप्नः यदा आत्मनः स्यादिः संस्कृतिर्न दु वास्तवी विद्याविद्ये मम धनु विद्युत्तव शरीरिणां मोक्षबन्धकरी आद्य मायया मे विनिर्मिते एकस्यैव ममांसस्य जीवस्यैव महामदे बन्धो अविद्यानादिर्विद्यया च तदेतरः अधपत्तस्य मुक्तस्य वैलक्षण्यं वदामि ते विरुद्धधर्मिणोस्ताद् स्तुतयोर्येकधर्मिणी सुवर्णवेदो सदृशः सखायौ यथुर्चैदौ कदनीडो च पक्षे एकस्तयो गादिति पिप्पलान्न मन्यो निरन्न अभिबलेन भूयान् आत्मनमन्यं च स वेद वेत्वान् अपिप्पलादो न तु पिप्पलादः यो अविद्यया युक्तः सदो नित्यपत्तो विद्यामयो यः सदु नित्यमुक्तः देहस्थो अभिन्न देहस्थो वेत्वान् स्वप्नात् यतोत्थितः अदेहस्थो अभिदेहस्य कुमुदिः स्वप्नदृक् यथा इन्द्रियार्थेषु गुणैरभिगुणेषु च दृश्यमानुषाहं कुर्यान्न वेद्वान् यस्तभिक्रियः दैवाधीने शरीरे अस्मिन् गुणभाव्येन कर्मणः वर्तमानः अपदस्तत्र कर्तास्मीति निबध्यते एवं विरक्तशयनः आसनाडनमज्जने दर्शनस्पर्शन भोजनश्रवणादिषु न तथा पद्यते वित्तं तत्राधिकं गुणान् प्रकृतिस्त्वाप्यसंसक्तो यदा कम सवितानिलः वैशारत्यात्मनो
त्यक्षया सङ्गशिदयः चिन्नसंशयः प्रतिबुद्ध इव स्वप्नान् नानात्वात् विनिवर्तते यस्य वेदसङ्कल्पाः प्राणन्तर्यमनोधियां प्रत्ययः स विनिर्मुक्तः देहस्थः अभिः तद्गुणैः यस्यात्मा हिंस्यते हिंसैर्येन किञ्चित् यदृच्छया आच्यदेव क्वचित् तत्र न व्यतिक्रियते बुधः न स्तुवीदन्न विद्यन्ते न निन्देद कुर्वतः सात्वसाधु वा वदतो गुणदोषाभ्यां वर्जितः समतृङ्मुनिः न कुर्यान्न वदेत् किञ्चिन्न ध्यायेत् सात्वसाधु वा आत्मरामाणया वृत्त्या विचरेत् जडवन्मुनिः शब्दब्रह्मणि निष्णातः न निष्णायात् परे यदि समस्तस्य समबलो ह्यतेनुमिव रक्षतः गां दुग्धदोहाम् असदिं च बाध्यां देहं पराधीनम् असत्प्रजां वित्तं तदीति कृतम् अङ्गवाचम हीनां मया रक्षति दुःखदुःखी यस्यां न मे पावनमङ्गकर्म स्थितिर्भव प्राणनिरोधमस्य लीलावतारेप्सितम् जन्म वा स्यात् वन्त्यां किलं तं विप्रियान्न धीरः एवं जिज्ञासया बोह्य नानत्वप्रममात्मनि अपारमेद विरजं मनोहमय्यार्प्य सर्वके यत्यनीशो तारयिदं मनो ब्रह्मणि निश्चलं मयि सर्वाणि कर्माणि निरपेक्षः समाचर षत्ताळुर्मे कदा शृण्वन् सुभद्रा लोकपावनैः गायन् अनुस्मरन् कर्मजन्म चाभिर्नयन् मुहुः मदत्यधर्मकामार्तान् आचरन् मदावाश्रयः लभते निश्चलां भक्तिं मय्युत्तव सनातने सत्सङ्गलब्धया भक्त्या मयि मांस उपासिता स वै मे दर्शितं सद्भिरञ्जसा विन्तते पदम् उतवाच साधुस्तवोत्तमश्लोक मद कीर्तृक्यविदप्रभुं भक्तिस्तुपयुज्येत कीदृशे सद्भिरात्रता एतन्मे पुरुषाध्यक्ष लोहाध्यक्ष जगत्प्रभो प्रणदाय अनुरक्ताय प्रपन्नाय च गत्यताम त्वं ब्रह्म परमं व्योमः पुरुष प्रकृते परः अवतीर्णहासि भगवन् स्वेच्छोपात्त पृथक् पपुः श्रीभगवानुवाच कृपालुरकृतद्रोहस्तिदिक्षुः सर्वदेहिनां सत्यसारो अनवत्यात्मः समः सर्वोपकारकः कामिरहदिदान्तो मृदुशुचिराकिञ्चनः अनिहो विदबुक् शान्त स्थिरो मच्चरणो मुनिः अप्रमत्तो गभीरात्मा तदिमान् जितसद्गुणः अमानिमानतकल्पो मैत्रकारुणिकः कविः आज्ञा एवं गुणान् दोषान् मया आदिष्टानपि स्वगान् धर्मान् सन्त्यज्य यः सर्वान् मां भजेत स सत्तमः ज्ञात्वाज्ञात्पाद ये वै मां यावान् यश्चास्मि यादृशः भजन्त्यनन्यभावेनः ते मे भक्ततमा मताः मल्लिङ्गमद्भक्त जनदर्शनस्पर्शनार्चनं परिचर्यास्तुतिः प्रह्व गुणकर्माणुकीर्तनं मत्कदा श्रवणे शक्त मदनुत्यानमुत्तव सर्वलाभोपहरणं दास्येनात्मनिवेदनं मज्जन्मकर्मकवदनं मम पर्वानुमोदनं गीतताण्डववादित्र गोष्ठिभिर्मद्गृहोत्सवः यात्रा बलिविधानं च सर्ववार्षिकपर्वसु वैदिकीतान्त्रिकी दीक्षा मदीयव्रततारणम् अमर्चास्थापने शतास्पदः संहृत्य चोद्यमः उद्यानभुवनाक्रीडं पुरं मन्दिरकर्मणि सम्मार्जुनोपलेपाप्यां शेखमण्डलवर्तनैः गृहशुश्रूषणं मह्यं दासवत् यदमायया अमानित्वम् अदम्बित्वं कृतस्य अपरिकीर्तनम्
अभिदेवावलोकं मे नोपयञ्च्यान्निवेदितं यद्यदिष्टतमं लोके यच्चादिप्रियमात्मनः तत्तन्निवेदयन् मह्यं तदनन्त्याय कल्पते। सूर्याग्निर्ब्राह्मणो गावो वैष्णवकं मरुज्जलं भूरात्मसर्वभूतानि पत्र पूजा पदानि मे सूर्यत्वविद्यया त्रयः अभिषाक्नौ यचेदमाम् आदित्येन तु विप्राख्ये गोष्वङ्ग यवसादिना वैष्णवे बन्धुसत्कृत्या हृदिके ध्याननिष्ठया वायोः मुख्यं धिया दोयः द्रव्यस्तोयं पुरस्कृतिः स्तन्द्रले मन्त्रहृदये भोगिरात्मानमात्मने श्रेतक्षम सर्वभूतेषु समत्वेन यचेतमाम् दिष्णेष्वेष्विधि मत्रूपं सङ्गचक्रगदां भुजैः युक्तं चतुर्भुजं शान्तं ध्यायन् अर्चेत् समाहितः इष्टाभूतेन मामेवं यो यचेत् समाहितः लभते मयि तद्भक्तिं मत्स्मृतिः साधु सेवया प्रायेण भक्तियोगेन सत्सङ्गेन विनोत्तव नोपायो विद्यते सत्रियं प्रायणं हि सदामहम् आदिदत् परमं गुह्यं शृण्वतो यदुनन्तन सुगोप्यमपि वक्ष्यामि त्वं मे भृत्यः सुहृत् सखाः इति श्रीमद्भागवते महापुराणे संहितायाम् एकादशोऽध्यायः श्री नमः शरणं नमः गोपिकाचरणस्मरणं गोविन्द गोविन्द अदत्वादशाध्यायः श्रीभगवानुवाच न रोदयति मां योगो न साङ्ख्यं धर्म एव च न स्वाध्यायस्तपस्त्याहो न इष्टाभूतं न दक्षिणा व्रतानि यज्ञच्छन्दांसि तीर्थानि नियमा यमः यथा वरुन्ते सत्सङ्ग सर्वसङ्गापहो हि मां सत्सङ्गेन हि तैतैः यादुताना मृगा खगाः अन्तर्वप्सरसो नागाः सिद्धश्चारणगुह्यकाः इत्यादरा मनुष्येषु वैश्यः सूत्रास्तयो अन्त्यजाः अजस्तमप्रकृतयस्तस्मिन् युगे अनघ बहवो मत्पदं प्राप्तस्त्वाष्टकायादवातयः वृषपर्वा बलिर्वाणो मयश्चाद विभीषणः सुग्रीवो हनुमान् वृक्षः गजो गुरुत्रो वणिक्पदः व्याधगुब्जा वृषे गोप्यः यज्ञपत्न्यस्तथा परे दे नादीत श्रुतिकना नोपसीद महत्तमः अव्रतादप्ततपसः सत्सङ्गान् माम् उपागतः केवलेन हि भावेन गोप्यः गावो नखः मृगः येन्द्यः मूढधियो नखः सिद्धः मामीयुरञ्जसा यम्नयोगेन साङ्ख्येनः दानव्रततपो अत्वरैः व्याख्यास्वात्याय संन्यासैः प्राप्नुयात् यत्नवानपि रामेण सत्तं मधुरां प्रणीते स्वाबल्किना मयि अनुरक्तचित्तः विघाडभावेन न मे वियोगतीव्रादयो अन्यं तदृश सुखाय दास्ताक्षणपशवा पृष्ठतमेन निधः मयैव वृन्दावन गोचरेण क्षणात्तवत्त पुनरङ्गदासां हीनाद मया अल्पसमा बभूवुः दानाविदन् मयि अनुशङ्कपत् देह स्वम् आत्मानं मनस्तदेदं यदा समादो मुनिः अप्तितो ये नत्यप्रविष्ट इव नामरूपे मत्काम रमणं मत्स्वरूप विदो अबलाः ब्रह्म मां परमं प्रावुः सङ्गच्छत सहस्रः तस्मात् त्वम् उत्सृज्य चोदनं प्रतिचोदनं प्रवृत्तं च निवृत्तं च श्रोतव्यं श्रुतमेव च मामेकं एव शरणम् आत्मानं सर्वदेहिनां या हि सर्वात्मभावेनः मया स्याः ह्यगुतोपयः उत्तवाच संशय शृण्वतः वाचं तव योगेश्वरेश्वर न निवर्तते आत्मस्तुकेन प्राप्यति मे मनः श्रीभगवानुवाच स एष जीव व्यवरप्रसूतिः प्राणिघोषेण गुहां प्रविष्टः मनोमयं सूक्ष्मवेद्य रूपं मात्रा स्वरो वर्ण इति स्तविष्टः यदा नरके
अनिलबन्तु रुष्मा बलेन दारुण्यधिमत्यमानः अनुप्रजादो हविषा समित्यते तथैव मे व्यक्तिरिगं हि वाणिः एवं गतिः कर्म कतिर्विसर्गो ग्रहणरसो दृक् स्पर्श श्रुतिश्च सङ्कल्पविज्ञानम् अधाभिमानः शत्रुनज सत्त्वतमोविकारः अयं हि जीवस्त्रीवृत्त अब्जयोनिरव्यक्त एको वयसः आत्यः विसृष्टशक्तिर्बहुधेय वादिबीजानि योनिं प्रतिपद्य यत्वत् यस्मिन्निदं क्रोधम् अशेषमोदं पडो यदा तन्तुविधानसंस्थः एषः संसारतरुः पुराणः कर्मात्मकः पुष्पफले प्रसूदे ते अस्य द्विजः सदमूलस्त्रीनाळः पञ्चस्कन्ध पञ्चरसप्रसूतिः दशैकशाखो सुपर्णनीडस्त्रिवल्कलो त्रिबलो अर्कं प्रविष्टः अदन्ति चैकं बलमस्य कृत्वा ग्रामेचर एकमरण्यवासः हंसः एकम बहुरूपमिज्यैर् मायामयं वेद स वेदवेदम् एवं गुरुवासन ऐकभक्त्या विद्याहुडारेण छेदेन धीरः विवृश्च जीवाशयम् अप्रमत्तः सम्पद्य चात्मानम् अधशास्त्रम् श्रीमद्भागवते महापुराणे पारमहंससंहितायाम् एकादशस्कन्धे द्वादशाध्यायः श्रीहरिनमः அப்போ இதான் கடைசி அத்தியாயம். 13 அத்தியாயம் ஹம்சாக்கியானத்தோட உற்பத்தி அடையுது. இப்போ 6வது நாள் பாராயணம். ரொம்ப கஷ்டம் முடிக்கிறது. எப்படியாவது முடிச்சணும்னு படிக்கிறதா இருக்குது. ரொம்ப கஷ்டமாக இருக்குது படிக்கிறதுக்கு. பகவானே अथ त्रयोदशाध्यायः श्रीभगवानुवाच सत्त्वरजस्तमेति गुणः भक्तिर्न चात्मनः सत्त्वेन अन्यतमो हन्यात् सत्त्वं सत्त्वेन चैव हि सत्त्वात् धर्मः भवेत् वृत्तात् पुंसमद्भक्तिलक्षणः सात्विकोपासया सत्त्वं तमो धर्मः प्रवर्तते धर्मः रजस्तमः हन्यात् सत्त्ववृत्तिरनुत्तमः आशु नश्यति तन्मूलः ह्यधर्मः उभये हदे आगम प्रजा देशः काल कर्म च जन्म च ध्यानमन्त्रादः संस्कारोः दशैदे गुणहेतवः तत्तत् सात्विकं येषां यद्यत् वृत्ता प्रचक्षते निन्तन्ति तामसं तत्तत् सहजं तत्त्वोपेक्षितं सात्विकान्येव सेवेदः पुमानसत्त्वविवृत्तैः ततो धर्मस्ततो ज्ञानं यावत् स्मृतिरबोहनं वेन सङ्घर्षजो वक्निदत्वः साम्यति तत्पणम् एवं गुणव्यत्ययजो தேக சாமியதி தத்கிரியா. இவ்வளோ கஷ்டப்பட வேண்டிய அவசியமே இல்லை. ராமான்னு சொல்லிட்டு போகிறது ஈஸி. எவ்வளோ கஷ்டமாக இருக்குது இந்த பாகவதம் படிக்கிறதுக்கு. அப்பா இதோட யார் கட்டினோம் அவ்வளோதான். ரொம்ப கஷ்டம் இதெல்லாம் படிக்கிறது. இதுதான் டைமு ரொம்ப இதுக்காக செலவு பண்ணி பகவத் விஷயந்தான் இருந்தால் கூட இது வாயில் நுழையாது. ரொம்ப எவ்வளோ சிரமத்தை கொடுக்குதுப்பா. ரொம்ப கஷ்டத்தை கொடுக்குது. அதோட பகவன் நாம ராமான்னு சொல்லிட்டு போகிறது ரொம்ப ஈஸி இதை படிக்கிறது காட்டிலும். सर फस्ट पश्यतां 13வது अध्यायम् अथ त्रयोदशाध्यायः श्रीभगवानुवाच सत्त्वं रजस्तमेति गुणवृत्तिर्न चात्मनः सत्त्वेन अन्यतमो हन्यात् सत्त्वं सत्त्वेन चैव हि सत्त्वधर्मः भवेत् वृत्तत् पुंसः मद्भक्तिलक्षणः सात्विकोपासया सत्त्वं ततो धर्म प्रवर्तते धर्मरजस्तमः अन्यत् सत्त्ववृत्तिरनुत्तमः आशु नश्यति तन्मूलः ह्यधर्म उपह्यते आगम अवः प्रजा देशः कालकर्म च जन्म च ध्यानं मन्त्राय अथ संस्कारः दशैतिः गुणहेतवः तत्तत् सात्विकं येषां यद्यत् वृत्तः प्रचक्षते निन्दन्ति तामसं तत्तत् राजसं तत्त्वोपेक्षितं सात्विकान्येव सेवेतः पुमान् सत्त्वविवृत्तये ततो धर्मस्ततो ज्ञानं यावत् स्मृतिरबोहनं वेन सङ्घर्षजो वह्निर्दत्वा साम्यति तत्पणम् एवं गुणव्यत्ययजो देहः साम्यति तत्क्रियः उतोवाच विन्तन्ति मत्यः प्रायणः विषयान् पदमापदां तथापि वञ्चते कृष्णः तत् कर्म कथं खखराचपत् श्रीभगवानुवाच अहमित्यन्यथा बुद्धिः
प्रमत्तस्य यथाश्रुतिः उत्सर्वति तजोर्वहं ततो वैकारिकं मनः अजोयुक्तस्य मनसः सङ्कल्पस्य विकल्पकः तदकामो ओणत्यानन्तदुत्सहः स्यात्ति दुर्मदेः करोदेः कामवशकः कर्मन् अभिजितेन्द्रियः दुःखदर्कानि संवस्यन् अजो वेगविमोहितः अजस्तमोप्यं यदपि विद्वान् विक्षिप्तति पुनः अदन्त्रितो मनो युञ्चन् दोषदृष्टिर्न सज्जते अप्रमत्तानुयुञ्चितः मनोः मय्यर्पयन् शनैः अनिर्वृण्णः यदा कालं जितश्वासो जितासनः एतावन्योः आदिष्टो मत्स्यः शनकादिभिः सर्वदमन आकृष्यः मय्यत्त आवेश्यते यतः उद्वाच यथा त्वं शनकादिभ्यो येन रूपेण केशवः योगमादिष्टवाणेदत् रूपमिच्छामि वेदितुं श्रीभगवानुवाच पुत्रः हिरण्यगर्भस्य मानसः सनकातयः पप्रच्छ पितरं सूक्ष्मं योगस्यैकान्तिकीं गतिं सनकातयोचः गुणेष्वाविशते चेदो गुणश्चेतसि च प्रभोः कथमन्योन्य संत्यागो मुमुक्षुरदितिदिशोः श्रीभगवानुवाच एवं पृष्टो महादेवः स्वयंवरबोधभावनः ध्यायमान प्रश्नपेचं नाप्यपद्यत कर्मदीः समम् अचिन्तयत् देवः प्रश्नपारं तिदीर्षया तस्याहं हंसरूपेण सकाशमहमं तदा दृष्ट्वा मां त उपप्रजः कृत्वः पादाभिमन्तनं ब्राह्मणकृतः कृत्वः पप्रचः को भवानिति इत्यहं मुनिभिः पृष्ठस्तत्त्वजिज्ञासुभिस्तदा यदवोचमहं देव्यस तदुत्तव निबोध मे वस्तुनो यद्यानात्वम् आत्मनः प्रश्न ईदृशः कथं घटेत वो विप्रा वक्तुर्वा मेक आशयः पञ्चात्मकेषु बोधेषु समानेषु च वस्तुतः को भवानिति प्रश्नो आचारम्भो ह्यनर्थकः मनसा वचसा दृष्ट्या गृह्यते अन्यैरभीन्द्रियैः अहमेव न मत्तो अन्यदिति बुद्ध्यत्वम् अंजसा गुणेशाविशते चेदुः गुणश्चेदसि च प्रजाः देवस्य देह उपयम गुणश्चेदो मतात्मकः गुणेषु चाविशच्चित्तम् आवीक्ष्णं गुणसेवया गुणश्च चित्तप्रभव मत्रूप उभयं त्यजेत् जाग्रत स्वप्न सुषुप्तं च गुणतो बुद्धिवृत्तयः दासं विलक्षणो जीवः साक्षित्वेन विनिश्चितः यर्हि संशति पन्तो अयम् आत्मनो गुणवृत्तितः मयिदुर्ये स्तुतजह्यात्यागस्तत् गुणसेतसाम अहङ्कारकृतम् बन्धम् आत्मनो अर्थविपर्ययम् वेत्वा निर्वृत्य संसारचिन्तां दुर्जहे स्थितम् स्थितस्त्यजेत् यावन्नानार्थदिः पुंसो न निवर्त्येत युक्तिभिः जागत्यपि स्वपन्नज्ञः स्वप्ने जागरणं यदा असत्वात् आत्मनो अन्येषां भावाणां तत्कृताभिधां कथयो हेतवश्चास्य मृषा स्वप्नदृशो यदा यो जागरे बहिरनुक्षणधर्मिणो अर्थान् भुङ्क्ते समस्तं करणे हृदि तत्सदृक्षान् स्वप्ने सुषुप्त उपसंहरते स एक स्मृत्यन्वयात्रि गुणवृत्तिदृक् इन्द्रियेशः एवं दृश्य गुणतः मनसस्त्रयवस्था मन्मायया मयि कृता इति निश्चितार्थाः संचित्य आत्म अनुमान सुदिक्तितीक्ष्ण ज्ञानासेन वशतमाखिल संशयातिम् ईक्षते विप्रममिदं मनसो विलासं दृष्टं विनष्टमधिलोलमलादं चक्रं विज्ञानमेकमुरुदेव विपाति माया स्वप्नस्त्रिता गुणविसर्गकृतो विकल्पः दृष्टिं ततः प्रतिनिवर्त्य निवृत्ततूष्णीं भवेन् निजसुखानुभवो निरीहः सन्दृश्यते क्वच यदिदम् अवस्तुवद्बुद्ध्या त्यक्तं प्रमाय न भवेत् स्मृतिर्नानिपातात् देहं च नस्मरम् अवस्थितम् उत्थितं वा चित्तो न पश्यति यदा अत्यगमत्स्वरूपं दैवादुपेदमुद दैववशादुपेदं दैवतभेदमुद दैववशादुभेदं वासो यदा परिकृतं मतिरामतान्तः देहोऽपि दैववशकः खलु कर्म यावत् स्वारम्भकं प्रति समीक्षते एव सासुः तं स प्रपञ्चं
अधिरूढसमाधियोगः स्वप्नं पुनर्न पचते प्रतिबुद्धवस्तुः मयैतत्तुक्तं वो विप्रा गुह्यं यत् साङ्ख्ययोगयोः जानिदम आहतं यज्ञं युष्मद्धर्मविवक्षया अहं योगस्य साङ्ख्यस्य सत्यस्य अर्थस्य तेजसः परायणं तेजश्रेष्ठः श्रेयः कीर्तेर्तमस्य च मां भजन्ति गुणाः सर्वे निर्गुणं निरपेक्षकं सुहृदं प्रियम् आत्मानं साम्यसङ्गातयो अगुणाः इति मे छिन्न सन्देहः मुनय सनकादयः सभाजयित्वा परयः भक्त्या कृणद संस्तवैः तैरहं पूजितः सम्यक् संस्तुतः परमशिवैः प्रत्ययाय स्वगं धाम पश्यतः परमेष्ठिनः इति श्रीमद्बाहुल्ये महापुराणे पारमहंस्याम् एकादशस्कन्धे त्रयोदशाध्यायः अथ चतुर्दशाध्यायः उतोवाच वदन्ति कृष्ण श्रेयांसि बहूनि ब्रह्मवादिनः तेषां विकल्पप्राधान्यम् उदाहो एकमुख्यता उतोवाच वदन्ति कृष्ण श्रेयांसि बहूनि ब्रह्मवादिनः तेषां विकल्पप्राधान्यम् उदाहो एकमुख्यता श्री हरि नमः शर्म गोविंद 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 जय जानिकांत स्मरण जय जय राम राम सीतापते राम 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 இதோட சப்தாக முறையில் ஆறாவது நாள் பாராயணம் பூர்த்தி அடையுது. ஏழாவது நாள் பாராயணத்தோடு மொத்தம் பூர்த்தி பண்ணிடலாம். நாம சங்கீர்த்தனம் தான் பெஸ்ட்டு. இதெல்லாம் பாராயணம் பண்ணுறது ரொம்ப ரொம்ப கஷ்டம். அதனால் நாம சங்கீர்த்தனம் தான் ரொம்ப ரொம்ப சிறந்தது. நாம சங்கீர்த்தனம் மாதிரி வரவே வராது. ஈஸியாகவும் இருக்கும். அதே சமயத்தில் பாகவத்தோட பவர் அது. பாகவதம் படிக்கிறத விட அதிகமான சக்தி உடையது பகவன் நாமம். ரொம்ப சுலபமானது, ஆனால் ரொம்ப சக்தி உள்ளது. இதெல்லாம் கடமுடான்னு படித்து நிறைய மிஸ்டேக்கும் வரும். இது பலன் உண்டு இல்லைன்னு சொல்ல வரல, ஆனால் அது ரொம்ப கஷ்டம். எல்லாராலையும் படிச்சிட முடியாது. நல்ல பண்டிதர்களால் மட்டுமே படிக்க முடியக்கூடிய விஷயம் இது பாகவதம். ஆனால் ராமநாம பாமரர்கள் கூட சொல்லலாம், யார் வேணாலும் சொல்லலாம். ஈஸியான விஷயம், கண்ணுக்கு தெரிஞ்ச விஷயம் இல்லையா. பண்டிதர்களால் மட்டும்தான் படிக்க முடியும். விஷயம் தெரிஞ்ச நல்லா சம்ஸ்கிருத நாலேஜ் உள்ளவங்க மட்டும்தான் படிக்க முடியும். எல்லாராலையும் படிச்சிட முடியுமா? ரொம்ப கஷ்டப்படணும். ஆமாம், கஷ்டப்பட்டு படிக்கணும். தமிழில் படிக்கிறவங்களே கஷ்டப்படுறாங்க. சான்ஸ்கிரிட்டில் படிக்கணும்னா ரொம்ப ரொம்ப கஷ்டம். அது எதுக்கு இவ்வளோ சிரமப்பட்டுன்னு என்ன பலன் கிடைக்குமோ, இந்த சிரமப்பட்டு என்ன பலன் கிடைக்குமோ அந்த பலனோட அதிகமான பலனை ராமநாமத்தினாலும் கிடச்சிடும். இந்த பலனும் கிடச்சிடும், பாகவதம் படிக்கிறதுனால கிடைக்கிற பலனும் கிடச்சிடும். அதே சமயத்தில் அதுக்கு மேலான பலனும் அஷ்டமா சித்தி, எல்லா பலனும் அஷ்டமா சித்திலாம் ஒன்றுமே இல்லை. மோட்ச பர்யந்தம் எல்லாமே பகவான் நாமாவே கொடுத்துரும். பாகவத்தினால் கிடைக்கக்கூடிய பலன் எல்லாமே ராம நாமத்தினாலே கிடச்சிடும். அதனால் சுலபமாக ராமராமான்னு சொல்கிறது தான் பெஸ்ட்டு. சரி, இப்போ நம்ம பூர்த்தி பண்ணிப்போம். षष्ठी प्रजाप्य परिपालयन्तां न्यायेन मार्गेण महिमैषः को ब्राह्मणेभ्यो सोमस्ते नित्यं लोकाः समस्ता सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि एतत् सकलं परस्मै नारायण इति समर्पयामि. அப்பா ஆள் விட்றா சாமி. இன்றைக்கி 6ஆவது நாள் முடிஞ்சுதான், அடுத்தது 7ஆவது நாள் பூர்த்தி பண்ணிட்டு அப்படியே ஏறு கட்டு ஃபுல்லாக எப்பா போதும். பாகவதம் படிச்சுது ரொம்ப கஷ்டமாக இருக்குது படிக்கிறது. எவ்வளோ சிரமப்பட்டு முடியணும்னு அவசியமே இல்லை. எவ்வளோ மகான்கள் பாராயணம் பண்ணியிருக்காங்க, அதை அப்படியே நம்ம ஃபாலோ பண்ணின்னு போயிடலாம் ஈஸியாக. அழகாக ராமராமான்னு சொல்லிட்டு போயிடலாம். அதான் ரொம்ப பெஸ்ட்டு. இவ்வளோ சிரமப்பட்டு படிக்க சொல்லி யாருமே நம்மளை பலவந்தப்படுத்தலை. ஏதோ முடிஞ்ச வரைக்கும் அப்பப்போ ஒரு 10 அத்தியாயம், ஒரு இல்லாட்டி ஒரு 2 அத்தியாயம் படித்தா கூட போதும். அதுவே புண்ணியம்தான், அவ்வளோதான். எவ்வளோ கஷ்டப்பட்டு படிக்க வேண்டிய அவசியமே இல்லை. அதோட ராமநாமம் ஈஸியாக சொல்லிட்டு போயினே இருக்கலாம். நம்மள தான் சுலபமான உபாயம் இருக்கும்போது ஏன் கடினமான உபாயங்களை தேடணும்? ரொம்ப ரொம்ப கடினம் இந்த பாகவத பாராயணம். ஆமாம், அதனால் எல்லாராலையும் படிக்க முடியாது. இப்படி சிரமப்படாதீங்க. ஈஸியாக ராமராமான்னு சொல்லிட்டு போகிறது பெஸ்ட்டு. அதுதான். ராம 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 ஸ்ரீ ராமார்ப்பண வஸ்து. ராம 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 ஸ்ரீ ராமநாथ सिंह की जय, श्रीमद् भागवत भगवान की जय, सकल साधु मंडली की जय. राम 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 राम